शुक्लाम् हरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरतवक्त्राद्याः पारिषद्याः परःशतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये। व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् महाशरात्मजम् वन्दे सुखतातम् तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतु। तैत्तरीयसंहितान्तर्गत कृष्णयजुर्वेदसंहिता प्रथमकाण्डप्रारम्भः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गणानाहम् त्वा गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदानः शृण्वन्नोतिभिः श्रीरसादनम् ॐ महागणपतये नमः। इषे त्वायवस्थो वायवस्थदेवो वः सविता प्रार्थयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्न्या देव भागमूर्जस्वते पयस्वते प्रजापतीरणमेवायक्ष्मामावस्थेन नीशतमाघशगुंसो रुद्रस्य हेतु परिवावृणक्तु ध्रुवा अस्मिन् गोपदौ स्यात् यजमानस्य पशून् पाहि। यज्ञस्य घोषदसि प्रत्युष्टकम् रक्ष प्रत्युष्टारादयः प्रेयमगाधिषणा बहिरच्छ मनुना कृता स्वधया विदष्टातावहन्ति कवयः पुरस्ताः देवेभ्योजुष्टमिह बर्हिरासदे देवानाम् वरिषोतमसि वर्षवर्धमसि देवबर्हिर्मा त्वान्वङ्मातिर्यक् पर्वतेनाध्यासमाक्ष क्षेत्रादेमारिषम् देवबलिशतवलिशम् विरोह सहस्रबलिशाभिभयगम् मृगेम पृथिव्या संवृजः पादिषु सम्भृता त्वा शम्भराम् यदित्तेरास्नाथीन्द्राण्ये सन्नहनम् भूषा चे ग्रन्थिम् ग्रथ्नाभुसदेमास्थादिन्द्रस्य त्वा बाहुभ्यामुद्यक्षे बृहस्पते मूर्ध्नाहराम् ुर्वन्दरे क्षमन्विहिदेवम् गममसि शुन्धद्धम् देव्याय कर्मणे देवयज्ञायै मादरिष्वन घर्मो सिद्ध्यौरसि पृथिव्यसि विश्वधायासि परमेण धाम्नादृगम् हस्तमाह्वार्वसूनाम् पवित्रमसि शतधारम् वसूनाम् पवित्रमसि सहस्रधारकम् हुतस्तोको हुता द्रप्सोऽग्नये बृहते नाकाय स्वाहाद्या वा पृथिवीभ्यः पुंसा विश्वायुः सा विश्वव्यथा सा विश्वकर्मा सम्प्रच्छर्धमृता वरेरोर्मिणेर्मधुमत्तमा मन्त्राधनस्य सातये सोमे नत्वा दक्ष्मीन्द्राय दधि विष्णो हव्यगम् रक्षस्व कर्मणेवाम् देवेभ्यश्चकेयम् वेधाय त्वा प्रत्युष्टकम् रक्ष प्रत्युष्टारातयो धूरसिधोर्वधोर्वन्दन्धोर्वदयोस्मान् धोर्वदिदम् धोर्वयम् वयम् धोर्वामस्तम् देवानामसि तस्मितमम् पप्रितमञ्जुष्टतमम् वह्नितमम् देवहूतममः कृतमसि हविर्धानन्द्रकम् हस्वमाह्वा मित्रस्य त्वा चक्षुषा प्रेक्षेमाभेर्मासं वित्था मा त्वा हि गुंसिषमुरुवाताय देवस्य त्वा सवितः प्रसवेऽश्विनाद्बाहुभ्याम् ओष्णाहस्ताभ्यामग्रये दुष्टम् निर्वभाम् यज्ञेशोमाभ्यामिदम् देवानामिदमुनः सहस्फात्यै त्वा नाराये सुपरभिविक्षेशम् वैश्वानरम् ज्योतिर्दृगुम्हन्ताम् दुर्गाद्या वा पृथि
पृथिव्योर्वन्दरक्षमन्भिक्यदित्या स्वोपस्थेधादयाम्यग्ने हव्यगुम् रक्षस्व देवोहस्रवितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे भुवोऽग्रे भुवोऽग्र इमै यज्ञम् न यथाग्रे यज्ञपतिम् धत्त युष्मानिन्द्रो वृणेत वृत्रतोर्ये योजमिन्द्रमवृणे ध्वम् वृत्रतोर्ये प्रोक्षिताग्नये भोजुष्टम् प्रोक्षाम्यग्ने सोमा देव्याय कर्मणे देवयज्ञाय अवधूतकुम् रक्षोऽवधूता अरातयो नित्यास्त्वगसि प्रतित्वा पृथिवीवे त्वसि शवणमधि वानस्पत्यम् प्रतित्वा दित्यास्त्वग्ने त्वग्ने स्तनोरधिवाचो विसर्जनम् देववीतये त्वा गृह्णाम्यग्रिरसि वानस्पत्यः स इदम् देवेभ्यो हव्यकम् सुशमिष विश्वेशमावदोर्जमावदद्युमद्वरदभयम् सङ्घातम् चेष्मवर्षवृद्धमधिप्रदित्वा वर्षवृद्धम् वेत्तु पराभूतकुम् रक्षः पराभूता अरातयो रक्षताम् भागोऽति वायुर्भोति विनक्तु देवो वः सविता हिरण्यवाणिः प्रतिगृह्णातु अवधूतकम् रक्षोऽवधूता अरातयो दित्या स्वगति प्रदित्वा पृथिवीवे त्वधिवस्कम्भनिरधि प्रदित्वा दित्या स्वग्वे त्वधिषणाधिपर्वत्या प्रदित्वा दिवस्कम्भनिर्वे त्वधिषणाधिपार्वदेयी प्रदित्वा पर्वतिर्वे त्व देवस्य त्वादविप्रथमे बाहुभ्याम् पोष्णाः भ्यामधिवपामि धान्यमतिथिमिति देवान् प्राणायत्वा पानायत्वा व्यानायत्वा दीर्घामनुप्रसिधिमायुषेधाम् देवो वः पिता हिरण्यपाणिः प्रतिगृह्णातु धिष्ठिरधिब्रह्म यच्छाग्नेग्निमादन्तहिनष्कव्यादगुम् सेधा देवयजम् वहनिर्दग्धगुम् रक्षो निर्दग्धारातयो ध्रुवमधिपृथिवेन्द्रगुम्हायद्रगुम्ह प्रजान्द्रगुम्हसजातानस्मै यजमानाय पर्योहधर्णवस्यन्तरिक्षम् दृगुम्ह प्राणन्द्रगुम्हापानन्द्रगुम्हसजातानस्मै यजमानाय पर्योहधरुणमधि दिवन्द्रगम् हचक्षरद्रगम् हश्रोत्रन्द्रगम् हजातानस्मै यजमानाय वर्योगधर्मासि दिशोद्रगम् हयोरिन्द्रगम् ह प्रजान्द्रगम् हतजातानस्मै यजमानाय वर्यो हग्रस्थप्रजामस्मै रयिमस्मै सजातानस्मै यजमानाय वर्यो हभृगो नामङ्गिरसान्तपदाधप्यध्वञ्जानि धर्मे कपालान्निव चिन्वन्ति वेधसः ओष्णस्तान्यमिव्रत इन्द्रभायोविमुञ्चता संवपामि समापो अद्भिरग्मदसमोषधयोरसेन सगुम् रेवतेर्जयतेभिर्मधुमतेर्मधुमतेभिः सृज्यध्वमद्भ्यः परिप्रजातास्वरमद्भ्यः पृच्छद्भञ्जनयत्यै त्वासंयोम्यग्नये त्वाग्नेशोमाभ्यामघस्य शिरोति घर्मादि विश्वाय रुप्रथ स्वरुते यज्ञपतिप्रथतान् त्वचम् गृह्णे श्वान्तरितकुम् क्षोन्तरिता अरादयो देवस्त्वादविराश्रमयतु वरिषिष्ठे अधिनागेऽग्निष्ठे तनुभम् मातिधाकग्ने हव्यगुम् रक्षस्व सम्ब्रह्मणा वृक्षस्वैकताय स्वाहा द्विताय स्वाहा त्रिताय स्वाहा आदत इन्द्रस्य बाहुरसि दक्षिणः सहस्रभृष्टिः सतते वायुरसि जिग्मते जा पृथिवीदेवय जन्योषध्यास्ते मोनम् माहिकम् शिशमपहतोरलु पृथिव्यै व्रजम् गच्छ गोस्थानम् वर्षतु ते द्यौर्वधानदेवदवितः परमस्याम् परामतिशतेन पाशैर्योस्मान् द्वेष्टियम् च वयम् दुष्पस्तमतो मामौकपहतोर पृथिव्यै देवैदन्ये व्रजम् गच्छ गोष्ठानम् वर्षतु तेभ्योर्वधानदेव सविदः परमस्याम् परावतिशतेन पाशैर्योस्मान्
्रेष्टियम् च वयम् विष्पस्तमतो मा मौरपहतोरः पृथिव्या अदेवयजना व्रजम् गच्छगोस्थानम् वर्षतु देव्योर्वधानदेव सविदः परमस्याहम् परामतिशतेन पाशैर्योऽस्मान् द्वेष्टियम् च वयम् विष्पस्तमतो मा मौगररुस्ते दिवम् मास्मान् बसवस्त्वा परिगृह्णन्तु गायत्रेण छन्दसा रुद्रा परिगृह्णन्तु त्रैष्टुभेन छन्दसादित्या त्वा परिगृह्णन्तु जागतेन छन्दसा देवस्य च पितुः सवे कर्म कण्वन्ति वेदसरितमश्रुतसदनमश्रुत श्रीरसिधा अधिस्वधा अस्युर्वीचाधिवस्वीचाधिपुरा क्रूरस्य विसृपो विरप्सिन्नु दादाय पृथिवीम् जीरदानुर्यामैरयम् चन्द्रमधिस्वधाभिस्तान् धीराधो अनुदृश्य यजन्ते प्रत्युष्टकम् रक्ष प्रत्युष्टारातयोग्नेस्ते तिष्ठेन तेजसा निष्ठपामि गोष्ठम् मा निर्वृक्षम् वादिनम् त्वापत्मसाहकम् संवाद्विवाचम् प्राणम् चक्षुश्रोत्रम् प्रजायोनिम् मा निर्वृक्षम् वाजिनीम् त्वासपत्रसाहीगुम् संवाद्यासानादौ मनसम् प्रजागुम् सौभाग्यम् तनो अग्नेरणव्रता भूत्वा सम्यक् केषु कृतायकम् सुप्रजलस्त्वा वयगुम् सुपत्नीरुपसेदि वा अग्ने सपत्रदम्भनमलब्धासो अदाभ्यम् इमम् विश्याभिवरुणस्य वा संयमबध्रेत सविता सुकेतः धातुश्च यो नौ सुकृतस्य लोकेऽस्योनम् मे सहपत्या करोमि समायुषा सम्प्रजया समग्नेवत्यसा पुनः सम्पत्नीवत्याहम् गच्छे समात्मा तनु वा मम महीनाम् पयोस्योषधीनागुम् रसस्तस्य ते क्षीयमाणस्य निर्वपामि महीनाम् पयोस्योषधीनागुम् रसो दध्येन त्वा चक्षुषा वेक्षे सुप्रजास्त्वा यतेजो द्वितेजो नु प्रेक्ष्यग्निस्ते तेजो मा विनयग्नेर्जिह्वासि सुभोर्देवानाम् धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे भव शुक्रमधिज्यो ज्योतिरभिते ज्योतिदेवो वस्विदोत्पुनाच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः शुक्रम् त्वा शुक्रायाम् धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि ज्योतिस्त्वा ज्योतिष्यर्तिस्त्वार्चिषि धाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि कृष्णास्याकरेष्टोऽग्नये त्वा स्वाहा वेदिरसि बर्हिते त्वा स्वाहा बर्हिरसि सुभ्य त्वा स्वाहा दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा स्वधा पितृभ्यवोर्भवर्हिणभ्य ऊर्जा पृथिवीम् गच्छत विष्णास्तोपास्योर्नामृतम् त्वा स्पृणामि स्वासस्थम् देवेभ्यो गन्ध सर्वोऽपि विश्वावसुर्विश्वस्मादेशतो विजमानस्य परिधिरडगीडित इन्द्रस्य बाहुरसि दक्षिणो विजमानस्य परिधिरडगीडितो मित्रावरुणौ त्वोत्तरतः परिधत्ताम् ध्रुवेण धर्मणा यजमानस्य परिधिरडगीडितः सूर्यस्त्वा पुरस्तात्पादुकस्याश्रियविषस्या वीतिहोत्रन्त्वा कवे द्युमन्तकम् समिधि मह्यज्ञे बृहन्तमध्वर विश्वयन्द्रस्थवसूनागम् रुद्राणामादित्यानागम् सरसचेतजुहोरुमभृभ्रुवाति घृताचेनाम्ना प्रियेण नाम्ना प्रिये सदसि चेतैता सदान् सुकृतस्य लोके पाविष्मा पाहि पाहि यज्ञम् पाहि यज्ञपतिम् पाहि मायज्ञनियम् भुवनमसि विप्रथस्वाग्नेयष्टलिदम् नमः ग्निस्वाह्वयति देव यज्ञाया उपहृते हि देवस्वादविदाह्वयति देव यज्ञाया अग्ना विष्णो मा वामवक्रमिषम् विजिहाथाम् मा सन्ताप्तम् लोकम् मे लोककृतो कृणुतम् विष्णास्थानमधीत इन्द्रो अकृणः वीर्याणि समारभ्योऽर्थो अभ्य
समकृतो यज्ञो यज्ञपतेरिन्द्रावान् स्वाहा बृहद्भाः पारिवाग्नेदुश्चरिता दामा सुचरिते भजमखस्य शिरोभिसञ्ज्योतिषाज्योतिरन्ता वाजस्य मा प्रथमेनोग्रभेणोदग्रभीर अथ समर्थनागुम् इन्द्रो मे निग्राभेणाधरागुम् अकः उद्ग्राभम् च निग्राभम् च ब्रह्म देवा अविवृधन् अथा समत्नानिन्द्राग्ने मे विशोचे नान्यस्यताम् वसोभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वात्तगुम् रिहाणाभियन्तु वजः प्रजायो निम्मा निर्मृक्षमाप्यायन्ता मा ववोषधयो मरुताम् पृषदयस्थदिवम् गच्छततो नो वृष्टिमेदया आयुष्पाहग्ने स्यायुम् मे पाहि चक्षुष्पाहग्ने चक्षुर्मे पाहि ध्रुवाधिजम् परिधिम् पर्यधत्था अग्ने देवमणिभिर्वीयमानः अन्तकेतमनुजोषम् भरा विने देशत्वदपचेतया तै यज्ञस्य पाथ उपसमितगुम् सर्गश्रावभागाश्चेषा बृहन्त प्रस्थयेष्ठापर्गिरदश्च देवा इमाम् वाचमुपविश्वे गृणन्त आसद्यास्मिन् मलिषिमादयध्वमग्ने रामपन्नगृहस्य सदसि साधयामि सुम्नाय सुम्निनी सुम्ने मा धत्तम् धुरिधुर्यो पादमग्ने दग्धायो शीततनो पाहिमाद्यदिवः पाहि प्रसिद्ध्यै पाहि दुरिष्ट्यै पाहि दुरध्मन्यै पाहि दुष्करितादविषन्नः पितुम् कृणुदुरदायो निज्ञस्वाहा देवागादुविदो गातुम् वित्त्वा गातुविदमनसस्पद इमन्नो देवदेवेषु यज्ञज्ञस्वाहा वाचिस्वाहा वादेधा उभावामिन्द्राग्नी आहुवद्भ्या उभारासदः सहमादयद्भ्यैः उभा दातारा विषागुम् रजेनामुभावाजस्य दादये हुमेवा अश्रपगुम् विभोरितावत्तरा वाम् विजामातुरुतवाघा स्यालात् अथा सोमस्य प्रयति युवभ्यामिन्द्राग्ने स्तोमम् जनया विनव्यम् इन्द्राग्नेन हतिम् पुरो दासपत्नीरधोनुतम् साकमेकेन कर्मणा सुचन्मस्तो मन्नवजातमद्येन्द्राग्नेरुत्रहणा जुषेथा उभाहि वागुम् सुभवाचो भवेविता वाजगम् सद्य उशते धेष्ठा वयमुत्वापशस्वथे रथम् न वाजसादरे द्विजे पोषन्न युज्महि पथस्पथः परिपतिम् वचस्या काव्येन कृतो अभ्यानडर्कम् सनोराधश्चुरुधश्चन्द्राग्राभियम् धियगुम् शीरथादिप्रपूषा क्षेत्रस्य पदिना वयगुम् हितेनैव जयामसि गामश्वम् पोषयित्वा सनो मृडातीदृशे क्षेत्रस्य पते मधुमन्दमोर्मिन्धेनुरिभवयो अस्मासु सूक्ष्मा मधुश्च्युतम् घृतमिवसुपोदमृतस्य नः पदयो मृडयन्तु अग्नेन यसुपथा राजे अस्मान् विश्वानि देव मयुनानि विद्वान् योऽभ्यस्मद्युहुराणवे नो भूयिष्ठान्ते नव मुक्तिम् विधेम आ देवानामपि पन्थामजन्मयच्छक्रवामतदनु प्रवोढुम् अग्निर्विद्वान् स यजात्से दुहो दासो अध्वरान् सरुतोऽन् कल्पयाति यद्वाहिष्ठन्तरङ्गने बृहदर्च विभावसो महिषी भक्त्वद्रजस्त्वद्वाजामुदीरते अग्ने त्वम् पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः भूश्च पृथ्वी बहुलान पूर्वी भवातो गायतनयानि संयोः त्वमग्ने व्रतवासि देवामर्त्येष्वा तञ्यज्ञेष्वेद्यः यद्वो वयम् प्रविनाम व्रतानि विदुषाम् देवा अपि दुष्टरातः अग्निष्टद्विश्वमापृणादि विद्वान् देवागम् मृतुभिः कल्पयादि ओ आ
उपवृन्दन्तु जीवसे दीर्घायुक्त्वायवर्च समोषधेत्राजस्मै नग्स्पथिते मैनगम्भिगुंशीर्देव श्रूरेतानि प्रवपे स्वत्युत्तराण्यशीयापो अस्मान् मातरः सन्धन्तु घृतेन नो घृतभुवः पुनन्त विश्वभस्पत्प्रवहन्तु हि प्रमुदाभ्यश्रुशिलाभूतये विशोभस्य तनोरसि तनुवम् मे पाहि महीनाम् पयोधिवर्चोधाधिवर्चो मयि धेहि वृत्रस्य गणेनिकासि चक्षुष्वाधिचक्षुम् मे पाहि यत्पदिस्त्वा पुनादु वाक्पदिस्त्वा पुनादु देवस्त्वा सविता पुनात्पच्छिद्रेण पवित्रेणवसो सौर्यस्य रश्मिभिस्तस्य ते पवित्रपदे पवित्रेण यस्मैकम् पुने यच्छगेयमावो देवादयीमहे सत्य धर्माणो अर्द्वले यद्वो देवास आगुरे यज्ञियासो हवामह इन्द्राग्ने व्यावा पृथिवी आपवोषधेस्तन्दे क्षाणामधिपतिरसिंहमासन्तम् पाहि आगोत्यै प्रियजेऽग्नये स्वाहा मेधायै मनसेऽग्नये स्वाहा दीक्षायै तपसेऽग्नये स्वाहा सरस्वत्ये भूष्णेऽग्नये स्वाहा पो देवेर्बृहतेर्विश्वसम्भुवोद्या वा पृथिवी उर्वन्तरिक्षम् बृहस्पतिर्नो हविषा बृधातु स्वाहा विश्वे देवस्य ने कर्मत्वो वृणेत सख्यम् विश्वे राज शुद्ध्यम्नम् वृणीत पुष्यते स्वाह सावयो शिल्पे सत्रे वामारभेदे वा पाधमास्य यज्ञस्योदृज इवान्धिजगुं शिक्षमाणस्य देहकृतम् दक्षम् वरुणजगुंसि साधिजयाधि विश्वादुरितातरे वसुकर्माणवधिरावगुं रुहेमोर्गस्याङ्गिरस्योर्णम् रदावोर्जम् मे यक्ष पाहि मामाहिगुंसेर्विष्णु शर्माधि शर्म यजमानस्य शर्म मे गच्छ नक्षत्राणाम् मादिकाशः पाहीन्द्रस्य योनिरसि मामाहिगुंसे कृष्यैत्वादुशस्यादेतु विप्पलाभ्यस्तौषधेभ्यस्तोपस्था देवो वनस्पतिरोर्ध्वो मा बाह्योदृज स्वाहा यज्ञम् मनसा स्वाहा द्या वा पृथिवेभ्याः स्वाहोरोरन्तरिक्षा स्वाहा यज्ञम् तातारभे दैवेन्द्रियम् वनामहे सुमृणीकामभिष्टदेव चोधान्यज्ञवाहसगुम् सुपादानो असद्वशे ये देवा मनो जाता मनो युजः सुदक्षा दक्षपितारस्तेन पान्तु तेनो वन्तु तेभ्यो नमस्तेभ्य स्वाहाग्ने त्वगुं सुजागृहि भयगुं सुमन्ति धीमहि गोपायन स्वस्तये प्रबुधेन पुनर्दतः तमग्ने प्रथमासि देवामर्त्येष्वा तञ्यज्ञेष्वेद्यः विश्वे देवा अभिमावृत्तम् पोषा सन्न्यासो मोराधसा देवः सविता वसोर्वसुधा पारः स्वे यत्सोमा भूयो भरवा पुनन् पोर्त्या विराधिमाहमायुषा चन्द्रमधि मम भोगाय भववस्त्रमधि मम भोगाय भवोऽस्रासि मम भोगाय भवहयोधि मम भोगाय भवशागोऽसि मम भोगाय भवमेषोऽसि मम भोगाय भव वायवे त्वा वरुणाय त्वा निरृत्यै त्वा रुद्राय त्वा देवीरापो अपान्नपाद्यभोर्मेहविष्यन्द्रियावान्मदिन्तमस्तम् भोमावक्रमिषमच्छिन्नन्तम् पृथिव्या अनुगेषम् भद्रादभिश्रेयः प्रेहि बृहस्पतिः पुरगेता ते अस्मक्षेमवस्य वरा पृथिव्या आरे शत्रोन्कृणिहि सर्ववीरजेतम गन्मदेवयजनम् पृथिव्या विश्वे देवायजुषन्त पूर्वरिक्सामाभ्याम् यजुषा सन्तरन्तो राजस्पोषेण समिषामदेमा
इयन्ते सुप्रतनोरिदम् वर्चस्तजातम् भवभ्राजम् गच्छ दूरसिद्धृता मनसा जुष्टा विष्णवे तस्यास्ते सत्यसमदः प्रसवे वाचो यन्त्रमशीय स्वाहा शुक्रमस्य मृतमसि वैश्वदेवगम् हविः सूर्यस्य चक्षुरारुहमग्ने रक्षणकणीनिकाञ्जेतसे भीयसे भ्राजमानो विपश्चिताचिदसि मनासि धीरसि दक्षिणादियज्ञिराजि क्षत्रियास्य भगतश्रेष्णेतानः सुप्राची सुप्रतीति सम्भवमित्रस्त्वा प्रतिबध्नातु कोषाध्वनः पात्रिन्द्रायाध्यक्षायानुत्वा माता अन्यता मनुपिता न भ्राता सगर्भ्यो न सखासयो ह्यस्ता देवि देवमच्चेभीन्द्राय सोमकम् रुद्रस्त्वा वर्तयतु मित्रस्य पथा स्वस्ति सोमदखा पुनरेहि सहरय्या अस्यति रुद्रास्यति निरस्यादित्यासि शुक्रासि चन्द्रासि बृहस्पति स्वा पुण्येरम् वदु रुद्रवसुभिराजिकेतु पृथिव्या स्वा मूर्धन्नाजिघर्मि देवयजनगिरायाः पदे यशपदि स्वाहा परिलिखितकुम् रक्षः परिलिखिता अराशयिदमहकुम् रक्षसो देवा अपि कृन्ता विजोऽस्मान् प्रियम् च वयम् विस्म इदमस्य देवा अपि कृन्ताम्यस्मे यस्त्वेरायस्तोतेरायः सन्देऽपि देव्योर्वश्यापश्यस्त्वत्पष्टेमतीतेतपेयसुरेतारे तो दधानावीरम् विजयतव सन्दृशिमाहगम् रायस्पोषेण वियोषम् अगुंशुनाचेगुंशुप्रच्छताम् परुषा परुर्गन्धस्ते काममवतु मदा जलसो अच्युतो मात्योऽसि शुक्रस्ते गृहोभिद्यम् देवगुं सवितारमोऽन्यो कविक्रतुमर्चापि सत्यसवदगुं रत्नसामभिप्रियम् मणिमूर्ध्वायस्यापतिर्भा अदिद्युदत्सवे मणिहिरण्यपानिरविमेतशुक्रतकृपासुवः प्रजाभ्यस्त्वा प्राणाय त्वा व्यानाय त्वा प्रजास्त्वमनु प्राणिः प्रजास्त्वामनु प्राणन्तो सोमन्ते क्रेणाम्योर्जस्पन्दम् वयस्पन्दम् वीर्यावन्तमभिवादिशाहकम् शुक्रन्ते शुक्रेण क्रीणामि चन्द्रम् चन्द्रेणामृतममृतेन संयत्ते गोरस्त्रे चन्द्राणि तपदस्तनोरति प्रजापतेर्वर्णस्तस्यास्ते सहस्रपोषणपुष्यन्त्याश्चरमेण वसुना क्रीणाम्यस्मे देवम् धर्मयि देवायश्रयन्तमस्मे ज्योतिः सोमविक्रयितमो मित्रो नगेहि सुमित्रधायिन्द्रस्योरुमाविशदक्षिणमुसन्नुसन्तज्ञस्योरस्योनग्स्वानभ्राजाङ्घारेभम्भारे हस्तसुभस्तकृशारभेदेव स्वमक्रयणास्तान् रक्षध्वम् मावोदभन् उदायुषा स्वायुषो दोषधेनागुम् रथेन पर्जन्यस्य सुष्मेणोदस्थामृतागुम् मनो कुर्वन्दरक्षमन्वेक्यदित्याः सदोऽस्यदित्याः सदासीदास्तभ्नाद्या वृषभो अन्तरिक्षमुलेतवरिमानम् पृथिव्या आसीदद्विश्वा भुवनानि सम्राद्विश्वेत्तानि वरुणस्य व्रतानि वने द्रव्यन्तरिक्षम् तथा नवाजवर्वत्सुपयो अग्निरासु हृत्सकृतम् वरुणो विक्ष्वग्निम् दिविसोर्यमदधात् स्वमद्रावुदत्यम् जातवेदसम् देवम् वहन्ति केतवः दृशे विश्वाय सूर्यम् उस्रावेतम् धूर्षाहावनश्रू अवीरहणौ ब्रह्मचोदनौ वरुणस्य स्कम्भनमधि वरुणस्य स्कम्भतर्जनमधि प्रत्यस्तो वरुणस्य पाशः प्रत्यवस्तभुवस्पते विश्वान्यभिधामानि मात्वा परिमरे विधन्मात्वा परिबन्धिना विधन्मात्वा वृकाघाय वो मागन्धर्व विश्वावसुराधगच्छेन भूत्वा परापथ यजमानस्य नो गृहे देवैः स्वग्स्कृतम् यजमानस्य स्वस्त्ययन्यस्य विपन्थामगस्महि स्वस्ति गामनेह संयेन विश्वा वृणक्ति विन्ददेव सुलमो
मित्रस्य वरुणस्य चक्षसे महो देवायदृशे देवजाताय केतवे दिवस्पुत्राय सूर्याय शकुंसद वरुणस्य स्कम्भनमसि वरुणस्य स्कम्भरज नमस्युन्मुक्तो वरुणस्य पाशः अग्नेरादित्यमधि विष्णवे त्वादोमस्यादित्यमधि विष्णवे त्वादिचेरादित्यमधि विष्णवे त्वाग्नये त्वाराय स्फोषता गुह्ने विष्णवे त्वाश्येनाय त्वा सोमभृदे विष्णवे त्वाया देधामानि हविषा यजन्ति दादे विश्वा परिभूरस्तु यज्ञङ्गयस्फारः प्रतरणस्तु वीरो वीरः प्रचरासो मधुर्यानदि ीरवरुणो वारुणमसि संयोग देवानागुं सख्यान्मा देवानामपशक्षि स्मत्यापदये त्वा गृह्णामि परिपदये त्वा गृह्णामि तनूनप्त्रे त्वा गृह्णामि शाक्वराय त्वा गृह्णामि षट्मन्नो ज्येष्ठाय त्वा गृह्णाम्यनाधिष्टमस्य नाधिष्ट्यम् देवानामोजोऽभिषस्ति पानभिष ेन्यमनुमे दीक्षापतिर्मान्यता मनुतपस्तपस्पतिरञ्जसा सत्यमुपगेतकम् सुविदे माधा अगुंशुरगुंशुस्ते देव सोमाप्यायतामिन्द्रायैकधनविधातुभ्यमिन्द्रप्यायतामा त्वमिन्द्राय प्यायस्वाप्याय सखी संज्ञा मेधया स्वस्तिरे देव सोमसुत्यामशीयेष्टाराय प्रेते भगाय प्रमृतवादिभ्यो नमो दिवे नमः पृथिव्या अग्ने व्रतपदे त्वम् व्रतानाम् व्रतपतिर मम धनो रेषाधात्वयि जातव धनो हियगुंसामयि सहनो व्रतपदे व्रतिनार्व्रतानि जाते अग्ने रुद्रियाधनोस्तयाह्वाहितस्यास्ते स्वाहा याते अग्नेयाशया रजाशया हराशया धनोर्वरिष्ठाय क्वरेष्ठोऽग्रं वच अपावधीन् द्वेषं वच अपावधि स्वाहा मित्रायने मेऽसि दिक्तायने मेऽस्यवदान्मानाधितमवदान्माव्यथितम् विदेरग्निर्नभो नामाग्नेऽङ्गिरो यो स्या पृथिव्यामस्यायुषाणाम् नेहियत्तेनाधिष्टम् नाम यज्ञयन्तेन त्वादधेऽग्ने अङ्गिरो यो द्वितीयस्याम् तृतीयस्याम् पृथिव्यामस्यायुषाणाम् नेहियत्तेनाधिष्टम् नाम यज्ञयन्तेन त्वादृधे जगुम्भेरधिमहिषेण स्युरप्रथस्वरुते यज्ञपदिप्रथताम् ध्रुवादिदेवेभ्यः शुम्भस्व देवेभ्यः शुम्भस्वेन्द्रघोषस्त्वा वसुभिः पुरस्तापादुमनोजवास्त्वा पितुभिर्दक्षिणतः पादु प्रदेतास्त्वा रुद्रेः पश्चात्पादु विश्वकर्मा त्वादित्तेरुत्तरतः पादु जगुम्भेरसितपत्नसाहे स्वाहा जगुम्भेरति सुप्रजावने स्वाहा जगुम्भेरतिरागस्पोषवने स्वाहा जगुम्भेरस्यादित्यवने स्वाहा जगुम्भेरस्यावह देवान् देवयते यजमानाय स्वाहा भूते स्वा विश्वायुरति पृथिवीन्द्रगुम्हध्रुवक्षिरक्षन्तरिक्षम् द्रगुम्हाक्षिरक्षिरतिरन्द्रगुम्हाग्नेर्भस्वास्यग्नेः पुरीषमसि युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विभश्चितः विहोत्रा दधेव युनाविदे गयन्महि देवस्य दवितः परिष्पुतिः सुभाग्देवदुर्यागम् आवदेव श्रुतौ देवेष्वाघोषे धावानो वीरो जायताम् कर्मण्यो यगुम् सर्वे न जीवामयो बहूनाम सद्वशी इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य वागुम् सुर इरावतीधेनुमतीभिभूतगुम् भूयवसिनि मनवे यशस्येः यस्कभ्राद्रोदधि विष्णुरेते दाधार पृथिवीमभितो मयूखैः
प्राजे प्रेतमध्वरम् कल्पयन्ति ऊर्ध्वम् यज्ञम् रयतम् माजे परदामेधाम् पुष्पम् पृथिव्या दिवो वा विष्णुभुत वा पृथिव्या महो वा विष्णुभुतभान्तरिक्षाध्यस्तौ पुनस्त बहुभिर्वधव्यैरा प्रयच्छ दक्षिणादोदधव्यात् विष्णोर्मुखम् वीर्याणि प्रवोचम् यः पार्थिवानि ममेरजागुम् श्रियोऽस्क्रभायदुत्तरगुम् तटस्थम् विचक्रमानस्त्रेधोरुगायो विष्णोरराटमधि विष्णो पृष्ठमधि विष्णोष्णप्रेस्थो विष्णो स्योरधि विष्णो दुरमधि वैष्णवमधि विष्णवे त्वा ृणुष्पवायप्रतिन्न पृथ्वीन्द्याधिराजेवामभागम् विभेन रश्मेव न प्रतिन्द्रो नानास्तादिविध्य रक्षतस्तपिष्ठैः परभ्रमासाशुजापदन्त्यनुस्पृशतिषदाशोशुजानः तमोगश्यज्ञेजक्वापतङ्गानसन्दितो विसृज विश्वगुल्काः प्रतिस्पशो विसृजतोऽन्यतमो भवा वायुर्विशो अस्यालब्धः यो नो दूरे अभगम् सोऽयोऽन्यज्ञे वागिष्ठेऽव्यधिरादधरिषीर उदग्ने तिष्ठ प्रत्यातनुष्मन्यमित्रागम् वोषदात्यग्महेते यो नो अरादिकम् समिधानचक्रे नीचागम् दक्षरसन्नदुष्करम् ऊर्ध्वोभवः प्रतिविध्याभ्यस्पदा विष्णुष्पदेव्याहन्यज्ञे अवस्थिरातनुहि यातजूनाम् जामिमजामिम् प्रमणेहि शत्रोणे ते जानाति सुमदैयविष्ठदेव ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि राजोऽद्युम्नान्यो विदुरो अभिद्योत् हेरग्ने अस्तु सुभगः सुदानुर्यस्वानित्येन हविधाय मुक्तैः पिप्रेषति स्वायुषिद्रोणे विश्वेदस्मै सुदिनासातु दृष्टिः अर्चामिते त्वमयङ्घर्वाक्सन्ते वावातादरतामियङ्गीः स्वस्वात्त्वा सुरथा वर्जये मास्मै क्षत्राणि धारयेरनद्योन् इहत्वा भूर्या च रेतु पद्मम् दोषावस्तर्ति दिवागुम् समनद्योन् क्रीडम् दत्त्वा सुमनदस्तवे माभिद्युम्नातस्तिवागुम् सोजनानाम् यस्त्वा श्वश्वस्तु हिरण्यो अग्न उपयादिवसुमदारथेन तस्य त्राता भवति तस्य सखा यस्तः दिक्ष्यमारुषद्युजोषते महोरुजामि बन्धुतावजोभिस्तन्मा विदुर्गौतमा तन्वियाय त्वम् न अस्य वचनस्य गिर्धिहोदरिजविष्ठतुक्रतोदमूलाः अश्वप्रजस्तरणयः सुषेवादन्द्रासो मृता अश्वविष्ठाः ते वायवः सद्ध्रियञ्जो विषद्याज्ञेतवनः पान्तमूला ये पायवो माम देयन्ते अग्ने पश्यन्तो अन्धन्तु हितादरक्षन् रक्षतान् सुहृतो विश्ववेदादित्सम् दरिद्रिपवो नाथजेभुः मया भयगम् तथन्यस्तो दास्तव प्रणेत्यस्यामवाजान् उभातगुम् सा सूदय सत्यता तेऽनुष्ठुजाकृणश्चक्रयाण अयाते अग्ने समिधाविधेम प्रतिस्तोमगुम् सस्यमानम् गृभाय दहाशसो रक्षसः पाह्यस्माम् ध्रुवो निजो मित्रमहो अवद्यात् रक्षोहणम् वाचिनमाजिघर्मि मित्रम् प्रतिष्ठमुपयामि शर्म सुशानाग्निकृतिभिः समिद्धः स नो दिवासरिणः पादुनक्तम् विज्योजिरा बृहता भाग्निराविर्विश्वानि कृणुते महित्वा वादेवेर्माया सहते दुरे वाशीते शृङ्गे रक्षते विनिक्षे उदस्वानासो दिविदन्त्वग्ने स्तिग्मायुधा रक्षसे हन्तवावु मदेजितस्य प्रदुजन् विभावानवरन्ते परिबाधो अदेवीः देव
ृभ्याभ्यामादेभ्यरचिनारिरचिपरिलिखितकम् रक्ष परिलिखितारादय इदमहम् रक्षसो देवाभिगन्तामिस्मान् वेड्रियन्ते वयम् दृष्म इदमस्य देवा अभिगन्तामि दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा सुन्धताम् लोकः पृषत नो यवोऽसि यवयास्मद्वेषो यवयाराधे पितृणागुम् सदनमस्तिर्विवग्रस्तभानान्तरिक्षम् प्रणपृथिवेन्द्रकम् भद्युदानस्त्वा मारुतो विनोदमित्रावरुणयोर्ध्रुवेण धर्मणा ब्रह्मवनिम् त्वा क्षत्रवनिगम् सुप्रजावनिगम् रायस्तोषवनिम् पर्योहाभिब्रह्मदृगम् क्षत्रन्द्रगम् ह प्रजान्द्रगम् ह रायस्तोषन्द्रगम् हृदयनद्यावा पृथिवी आवृणेथामिन्द्रस्य सदोऽसि विश्वजनस्य छाया परित्वा गिर्वणो गिर इमा भवन्त विश्वतो वृद्धायुमनवृद्धयाजुष्टा भवन्त जुष्टय इन्द्रस्य स्योरथेन्द्रस्य ध्रुवमस्यैन्द्रमदीन्द्राय त्वा रक्षोहणो बलगहनो वैष्णवान् घना वेदमहन्तम् बलगमुद्वपामि यन्नः समानो यमसमानो निजघानेदमेनमधरङ्करोमि यो नः समानो यो समानो राधीयति गायत्रेण छन्दसा बबाढो मनः किमत्र भद्रम् तन्नौ सह विराडजितपत्रः सम्राडजिभ्रातृव्यः स्वराडस्यभिमानिः विश्वाराडसि विश्वासान्नाष्टाणागम् रक्षोहणो बलगहनः प्रोक्षामि वैष्णवान् रक्षोहणो बलगहनो वनयामि वैष्णवान् यवोदि यवयास्मद्वेषो यवयारादि रक्षोहणो बलगहनो वस्त्रणामि वैष्णवान् रक्षोहणो बलगहनोऽभिजुहामि वैष्णवान् रक्षोहणो बलगहनोपदधामि वैष्णवी रक्षोहणो बलगहनोपर्युहामि वैष्णवी रक्षोहणो बलगहनोपरि स्तृणामि वैष्णवे रक्षोहणो बलगहनो वैष्णवे बृहन्नति बृहद्रा वा बृहदीमिन्द्राय वाचम् वदा विभोरथे प्रवाहनावन्धिरजिहव्यवाहन स्वात्राधिप्रचेदास्तुसोति विश्ववेदा भुजिरति नविरङ्घारिरधिरम्भारिरवस्विरजिजुवस्वान् सिन्धोरधिमार्जालेयः सम्राडति विशालप्रणत्योभस्वानसंवृष्टोदिहव्यसोदरदधामाजिदवज्योतिर्ब्रह्मज्योतिरधिदुवर्धामाजोक्षेकपादयिरसि ेन पारिवाग्नेभ्यमतनागृभ्याद्वेषाभ्यान्यकृतेभ्य उर्यन्ता शिवलोचग्स्वाहा दुषानो अब्दुराज्यस्य वेदस्वाहा यन्न अग्निर्वरिवस्कृणा त्वयम् मृषः पुरये दुर्प्रभिन्दन् अयकम् शत्रोञ्जयतु चलकृषाणोऽयम् वाचञ्जयतु वाचसातौ उर्विष्णो विक्रमस्वो रुक्षयाय नः कृधि घृतम् घृतयोनेऽपि वप्रप्रयज्ञपतिन्दिरा सोमोजिगादिगादिभिर्देवानामेति निष्कृतमृतस्य योनिमासदमजित्याः सदोऽस्यजित्याः सद आसीदैषवो देवसवितः सोमस्तकम् रक्षध्वम् मा वोदभदे सत्त्वकम् सोम देवो देवानुपागाजमहम् मनुष्यो मनुष्यान् सह प्रजगातः रायस्पोषेण नमो देवेभ्यस्वधा पितुर्भ्य इदमहम् निर्वरुणस्य पाशात् सुभरभिविक्षे वैश्वानरञ्जोग्ने व्रतपदे त्वम् व्रतानाम् व्रतपतिरसिया मम तनोस्त्वय्यभोधियगम् सामयया तव तनोर्मय्यभो देशासा त्वयि यथा यथन्नो व्रतपदे व्रतिना व्रतानि
अत्यन्यानगान्नान्यानुपागामर्वाद्वापरेरविदम् परोपरेस्तन्त्वायुषेवैर्नवम् देव यज्ञायै देवस्तादविदामध्वानक्तोरधेत्रायस्मै नग्स्पथिते मै नगंहिगम् धेर्दिममग्रे नमालेखीरन्तरिक्षम् मध्ये नमाहिगम् ते पृथिव्यासम्भव वनस्पते शतवलशो विलोहसहस्रवलशाविरयगम् गृहे भयम् स्फुधिदस्ते निजान प्रणिनाय महते सौभगायाच्छिन्नाराय सुवीरः पृथिव्यै त्वान्तरिक्षाय त्वा दिवे त्वा सुन्धताम् लोकः पितृषदनायवो यवयास्तद्वेषो यवया राजे पितृणागिम् सदनमधि स्वा वेषोऽस्य ग्रेकाने तृणाम् वनस्पतिरधित्वा स्थास्य हितस्य वित्ता देवस्त्वा स पिता मध्वानक्तु सुविप्पलाभ्यस्तौ रथेभ्यबुद्धिमग्रस्तभानान्तरिक्षम् वृणपृथिवीमुपरेण हते देधावान्यस्मसि मध्ये गावो यत्र भूरिशृङ्गा अयासः अत्रा हतदुर्गायस्य विष्णा परमम् पदमवभाति भूरेः विष्णा कर्माणि पश्य लयलो व्रतानि पश्ये इन्द्रस्य यज्ञः सखा तद्विष्णा परमम् पदकम् तदा पश्यन्ति सूरयः दिवि भजक्षुरातम् ब्रह्मवनिन्द्वाक्षत्रवनिगम् सुप्रजावनिगम् रायत्वाधवनिम् वर्योहामि ब्रह्मदृगम् क्षत्रन्द्रिगम् प्रजान्द्रिगम् रायत्वाषन्द्रिगम् परिवेरधिपरित्वा देवेर्विशाम् परिमगम् रायस्त्वाषादिगमानम् मनुष्यान्तरिक्षस्य त्वासानामवगूहामि त्वपवीरस्युपो देवान् देवेऽर्विषः प्रागुर्वह्निर्विशतो बृहस्पते धारयावसो निभव्याते स्वदन्तान् देवत्वष्टर्वसुरन्वरेव तीरवध्वमग्ने जनित्रमसि वृणौष्ठ उर्वश्य स्यायुरसि पुरोरवाधृते नाग्ते वृषन्दधाथाम् गायत्रम् छन्दान प्रजाय स्वत्रैष्टुभग्जागतम् छन्दान प्रजाय स्वभवदन्नः समनसौ समोकसावरेपसौ मा यज्ञकम् युगम् दृष्टम् मा यज्ञपदिम् जातवेदतो शिवो भवतमद्यनः अग्नामग्निश्चरति प्रविष्टर्हीणाम् पुत्रो अधिराजयेशः स्वाहाकृत्य ब्रह्मणा तेजुहो विमा देवानाम् विषया गर्भाकथेयम् आददर्गस्य त्वा देवः विश्वासेनारभे सरिषामानुषानभ्यस्तौषधेभ्यः प्रोक्षाम्यपाम् पेरुरसि स्वात्तम् चित्सदेवगम् हव्यमापो देवी स्वरतैनगम् सन्ते प्राणो वायुना गच्छतागम् संयजत्रैरङ्गानि संयज्ञपतिराधिराधृते नात्तौ पसुन्द्रारे छागुम् रेवतेर्यज्ञपतिम् प्रियथाविशतो अन्तरिक्षसजोर्देवेण वादेनास्य हविषस्मनाय च समस्य तनुवा भवर्षीयोर्षीयसि यज्ञे यज्ञपतिम् धा पृथिव्या संवृजपाहि नमस्तादानार्वाग्रेहि घृतस्य मुल्यामनुसः प्रजया सह राजस्तोषेणापो देवी शुद्धायुवः शुद्धा यूयम् देवागुम् भूड्भगम् शुद्धा वयम् परिवृष्टा परिवे ष्टारो वो भूयास्माप्यायताम् प्राणस्थाप्यायताम् चक्षुस्थाप्यायताम् श्रोत्रन्दाप्यायताम् यादे प्राणान् शुद्धगामया चक्षुर्या श्रोत्रम् यत्ते क्रूरम् यदास्थितम् दत्ताप्यायताम् तत्त एतेन शुन्धतान्नाभिस्थाप्यायताम् वायुस्थाप्यायतागुम् शुद्धाश्चरित्राश्रमभ्यस्त मोढधेर्भ्यस्यम् पृथिव्यै नमोऽभ्यामोढधेत्रायस्मै नग्स्पथिते मै नगम् हिगम् ते रक्षसम्
भावोऽसीतमहकम् रक्षोधमम् तमो नयामि योऽस्मान् ज्येष्ठियम् च वयम् विष्मयुदमे नम समन्तमो नयामीषेत्त्वा हृदेन द्या वा पृथिवी प्रोन्वाथामच्छिन्नोराय सुवीरपुर्वन्धरक्षमन्विवायो वीगस्तोकानागस्वाहोर्ध्वनभगम् मारुतम् गच्छतम् सन्ते मनसा मनस्सम् प्राणेन प्राणो युष्टम् देवेभ्यो हव्यम् हृतवत्साहैन्द्रः प्राणो अङ्गे अङ्गे निदेध्यतैन्द्रो बालो अङ्गे अङ्गे विवो भुवद्देवत्पष्टर्भूरिदेशकम् समेतुषुलोपायत्सलक्ष्मानो भवथ देवत्रायन्तमवशेषकायो नत्वा मारापितरो मदन्तः श्रीरस्यज्ञत्वा श्रीनात्वा ृद्धि पोष्णोरग्रस्यापामोषधेनागुम् रोगश्ले श्रुतम् श्रुतपावानः पिबतवसाम्बसापावानः पिबतान्तरिक्षस्य हविरधि स्वाहा त्वान्तरिक्षाय दिश प्रदिश आदिश विदिश उद्दिश स्वाहा दिभ्यो नमो दिभ्यः समुद्रम् गच्छ स्वाहान्तरिक्षम् गच्छ स्वाहा देवगुम् प्रवितारम् गच्छ स्वाहा होरात्रे गच्छ स्वाहा मित्रावरुणो गच्छ स्वाहा सोमम् गच्छ स्वाहा यज्ञम् गच्छ स्वाहा छन्दागुंसि गच्छ स्वाहा द्यावा पृथिवी गच्छ स्वाहा नभो दिव्यम् गच्छ स्वाहाग्न्यम् वैश्वानरम् गच्छ स्वाहाभ्यस्तौषधेभ्यो मनो मे ्रियच्छ तनोन्वजम् पुत्रम् नत्तारमशीयसुखसितमभिरोस्मान् द्वेत्रियम् च वयम् दुष्मो धाम्नो धाम्नो राजन्वितो वर्णनोमुञ्चयलाभो अग्निया वरुणे विषमामयतो वर्णनोमुञ्च हविष्मके विमापो हविष्मान् देवो अर्धरो हविष्मागुम् आविवासति हविष्मागुम् अस्तुतोर्यः ोपन्नगृहस्य सदसि साधयामि सुम्नाय सुम्नये सुम्नेनाधत्तेन्द्रार्णियोर्भागधेयेष्ठमित्रावर्णयो भागधेयेष्ठविश्वेधाम् देवानाम् भागधेयेष्ठ यज्ञे जागृता रे त्वा मनधे त्वा दिवे त्वा सूर्याय त्वोर्ध्वमिमध्वरम् कृतिदिविदेवे लोत्रायच्छतोमराजन्येष्यवरोहमाभेर्मासम् विच्छामा त्वा हि गुंसिषम् प्रजास्त्वमुपावरोहम् प्रजास्त्वामुपावरोहम् सुशृणोत्वर्गः समिधाहवम् मे शृण्वन्त्वापो धिषणाश्च देवीः शृणोदग्रामाणो विदुषो न यज्ञकम् शृणोति देवः सविताहवम् मे देवीरापोहमान्नपाद्यभोर्मिहविष्यन्द्रियावान्मलिन्दमस्तम् देवेभ्यो देवत्राधत्त शुक्रकम् शुक्रवेभ्यो येषाम् भागस्थ स्वाहाकार्षिरस्य पापाम् मृद्धकम् समुद्रस्यवोक्षित्यामुन्नये यमज्ञे वृक्षमत्यमा वो वाजे ऋजञ्झुनाः स यम् दाशस्वतीर्षः त्वमग्ने रुद्रो असुरो महो दिवस्त्वम् सद्वमारुदम् वृक्षदीशिषे त्वम् वाजेरुणेर्याशिषम् गयस्त्वम् पोषाभिधतः पातिमुत्मनाः आवो राजानमध्वरस्य रुद्रगम् होतारगम् सत्ययजगम् रोदस्योः अग्न्यम् पुरातनयज्ञो रजित्ताभ्यरण्यरूपमवयर्णध्वम् अग्निर्होतानिषसा दायदीयानुपस्थे मातस्तुरभावलोके युवागवः पुरुनिष्ठरिता वा धत्ता कृष्णेनामुदमध्य युद्धः साध्वेमगद्येव बीजन्नो अर्धयज्ञस्तु जित्वामविदामगुह्याम् सायुरागाच्छुरभिर्वसानो भद्रामगद्देव होतिम् नो अद्य आक्रन्दनग्निस्तनयम् निपद्योः क्षामारेहदीरुधस्तमञ्जन् सद्यो यज्ञानो विहि विद्धो अक्षदारोदसी भानुना भाक्यन्तः देवसो निपुर्वनेकहोदर्दोषावस्तोरेरिरे यज्ञिया सह
क्षामेव विश्वा भुवनानि यस्मिन् सर्वभुवनानि पावके तुभ्यन्ताङ्गिरस्तव विश्वाः सुक्षितयः पृथक् अग्ने कामायये विरे अस्यामदम् काममग्ने तवोत्यस्यामरैगुम्रैव सुवीरम् अस्यामवाचमभिवाचयन्तोऽस्यामद्युम्नवच राजयन्ते श्रेष्ठयविष्टभारताग्नेऽद्युमन्तमाभरा वसो पुरःप्रथमम् रयम् सश्विदानस्तन्यतो रोचनस्था अजरभिर्नानदद्भर्यविष्ठः यः पावकः पुरतमः पुरोणि पृथोऽन्यभिरनयादिभर्वन् आयुष्टे विश्वतो दधयमग्निर्वरेण्यः पुनस्ते प्राणाय युवरायक्ष्वकुम् सुवामिरे आयुर्दा अग्ने हविषो विदानाभृतप्रदेकोऽभृतयो निरेधि घृतम् ये त्वामधुता ऋगव्यम् विदेव पुत्रमभिरक्षताधिमाम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टुतिम् दिवस्मयत् प्रथमम् यज्ञे अग्निरस्मद्वितीयम् परिजातवेदाः तृतीयमप्सुधमनाजस्रमिन्धानयेनञ्जरत स्वाधेः सृजः पावकमञ्जोऽग्ने बृहद्विरोचसे तम् हृदयभिराहुतः दृशानो रत्मगुर्व्याव्यद्यौ दुर्वर्णमाय श्रियेरुदानः अग्निरमृतोऽभवद्वयोभिर्यते नन्द्यौरजनयत्सुरेणाः आयविषे नृपथिन्ते जनानक्षुजयतोन्द्यौरभीजे अग्निश्रद्धवनभज्ञयुवानग्निस्वाधियम् जनयत्सूदयच्च स ते गीयसा मनसा त्वोतभुतशिक्षस्व भक्त्यस्य शिक्षोः अग्ने राजो नृतमस्य प्रभूतौ भूयावते सुष्ठुदयश्चमस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रातहारयम् विश्वायश्चर्षणीरभ्यासावाचेषु सा सहत् तमग्ने पृतनासहकम् रयिगुम् सहस्वराभर त्वगुम् हि सत्योऽद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय मेधसे स्तोमैर्विधेमाग्नये रत्नाहिसूनो अस्य द्वसद्वा चक्रे अग्निर्धनुषाज्वान्नम् सत्त्वन्नवोर्जस नवोर्जन् धाराजैरवृकेक्षे छन्दः अग्नायोगम् शिभवसहा भगवोर्जमिषञ्चनः आरे माधस्वदुच्छुना अग्ने पवस्वस्वपा अस्मे वर्तः सुवीर्यम् दधत्पोषकम् रयिम् मयि अग्ने पावकरोजिषा मन्द्रया देव जिह्वया आदेवानिवक्षियक्षिजा सः पावकजे दिवोऽग्ने देवायुम् निहावः उपयज्ञम् हविश्चनः अग्न्यश्रुचिवदनमस्तु सर्वे प्रश्रुतिः कविः श्रुचिरोचन आहुतः उदग्ने श्रुतिरस्तव शुक्राभ्याजन्तगीरते तवज्योतिरशक्तयः ॐ आददे ग्रावास्यध्वरगद्देवेभ्यो गम्भीरमिमध्वरङ्गद्भ्युत्तमेन बलिरेन्द्राय सोमगम् सुषुतम् वसुमन्दम् वयस्पन्दम् वृष्टिवमिन्द्राय त्वा वृत्रघ्न इन्द्राय त्वा वृत्रदुर इन्द्राय त्वाभिमादिघ्न इन्द्राय त्वा दित्यवद इन्द्राय त्वा विश्वदेव्यावदे स्वात्रास्थवृत्रदुरो राधो गोत्तामुदस्य पत्ने स्तादेवेर्देवत्रयमै यज्ञम् धत्त्वापहूता सोमस्य पिबतोपहूतो युष्माकम् सोमः पिबधुयत्ते सोमधीर्योधर्यत्पृथिव्यायधुरावन्दरिक्षेते नास्मै यजमानायोराया कृत्यधिशात्रेवो चोधिरणे वीडू सती वीडये छामोर्जम् दशा छामोर्जम् मे धत्तम् मावागम् हिगम् सिषम् मामाहिगम् सिष्टम्रागपाकुतकशराक्ता स्वादिशाधावन्तम् वनेश्वरा
यत्ते सोमाजाभ्यन्नामजागर्भितस्मै ते सोमसोमा यस्वाहा वाचस्पदयेव वस्तवाजम् वृषा विष्णा अगुंशुभ्याम् कथस्ति भूतो देवो देवानाम् पवित्रमसि येषाम् भागो दिनेभ्यस्मास्वाम् कृतो दिमधुमदे नैषस्कृतिविश्वेभ्यस्तेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्मात्पूर्वन्तरिक्षमन्विः स्वाहा प्रभवः सूर्याय देवेभ्यस्त्वामरे ेतोऽस्यन्दर्यच्छमघवन् पाहि सोममुरुष्टराजस्समितो यस्मान्तस्ते तथा विद्या वा पृथिवी अन्तरुन्तरिक्षगम् सजोषा देवेरवरे परेष्टान्तर्यामे मघवन्मादयस्व स्वाङ्कृतासि मधुमदेर्नगिषस्कृतिष्वेभ्यस्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टोर्वन्तरिक्षमन्वय स्वाहाभवः सूर्याय देवेभ्यस्तामरेभ्यदेयोनाय त्वा आवायो भोषसुति बाहुवः सहस्रम् ते नियतो विश्ववार उपोदेरन्धो मध्यमयामि यस्य देवदधिदेवोः भवेयम् उपयामगृहीतोऽसि वायवे त्वेन्द्रवायूमे सुराः उपप्रयोभिरागतमिन्दवो वा मुशन्तिः उपयामगृहेतोऽसीन्द्रवायुभ्याम् वेषदेयो यस्योषाभ्याम् त्वा अयम् वाम् मित्रावरुणा सुतः स्वमरतावृथा न मे विहश्रुतगुम्हरम् उपयामगृहेतोऽसि मित्रावरुणाभ्याम् वेषदेयो निरृतायुभ्याम् त्वा याभाङ्कषा मधुमत्यस्मिना सूनृतावती तया यज्ञम् विमिक्षतम् उपयामगृहेतोऽस्तिभ्याम् वैषदेयो निर्माद्भ्येभ्याम् त्वा प्रावर्यो विमुच्ये धामश्विना वेह गच्छतम् अस्य सोमस्य पीतये उपयामगृहेतोऽस्यष्टिभ्याम् मेषदेयोरश्विभ्याम् त्वा अयम् वेनश्चोदयप्रष्टिगर्भाज्योतिर्जरायोरजो विमाने इममवागम् सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति उपयामगृहेतो विषण्णाय मेषदेयोरभीरताम् पाहि ताम्रक्रथा पूर्वसा विश्वक्षेमथा ज्येष्ठताजम्बरिषदगम् सुपर्वितम् प्रतिदीनम् भजनम् दोहसे गिरासञ्चयम् दमनुया सुवर्धसे उपयामगृहेतो सुवर्गाय द्वेषदेयो नः प्रजाः पाहि ये देवा दिव्येकादशस्थ पृथिव्या मध्येकादशस्था सुषदो भगिनैकादशस्थे देवा यज्ञमिमञ्जुषद्धोपयामगृहेतोऽस्याग्रयणाभिस्वाग्रयणाजिन्वयज्ञजिन्वयज्ञपतिमभिषवनापाहिष्णस्त्वाम् पाहिविषन्वम् पाहेन्द्रियेणैषदेयोधिर्विश्वेभ्यस्त्वा देवेभ्यः त्रयंशत्रयश्च गणिनो रजन्तो दिवगम् रुद्रा पृथिवीम् च सजन्ते एकादशासो अप्सुरसुदगम् सोमञ्जुषन्तागम् सवनाय विश्वे उपयामगृहेतोऽस्याग्रयणाधिस्वाग्रेणो जिन्वयज्ञम् जिन्वयज्ञपतिमभिरवनापायविष्णस्त्वाम् पादुविषन्तम् पाहेन्द्रियनेतदेयो निर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहेतोऽसीन्द्राय त्वा बृहद्वदेवयस्पदमुक्थायुवेयत्त इन्द्रबृहद्वयस्तस्मै त्वा विष्णवे तेषयो निरिन्द्राय त्वोक्थायुवे मूर्धानम् दिवो अरतिम् पृथिव्या वैश्वानमृताय जातमग्निम् कविगम् सन्दायमतिथ्यञ्जनानामासन्नापात्रम् जनयन्त देवाः
ग्नेवैस्वाधराय ध्रुवाध्रुवक्षध्रुवाणा ध्रुवनमोच्युतानामच्युत क्षिप्तमयेभिरेयोरिरग्नयेत्वावैस्वाधराय मधुश्च माधवश्च शुक्रश्च शुचिश्च नभश्च नभस्यश्चेषश्चोर्जश्च नभश्च नभस्यश्च तपश्च तपस्यश्चोपयामगृहेदोजघुम् सर्पोऽस्य गुम्हस्पत्याय त्वा इन्द्राग्नेयागम् सुरङ्गेऽभ्यर्नभोवरेण्यम् अस्य पारन्धेऽभिता उपयामगृहेदोषेन्द्राग्निभ्याम् वेददेयोरिन्द्राग्निभ्याम् त्वा होमादश्चर्षणे हृदाविश्वे देवासागता दाश्वागुंसो दाशुषः सुतम् उपयामगृहेदोषिविश्वेभ्यस्त्वा देवेभ्यगेषदेयोर्विश्वेभ्यस्त्वा देवेभ्यः मरुत्तन्द्रम् विषभम् वा वृधानमगवायम् दिव्यगम् शासमिन्द्रम् विश्वासाहमवसे नूतनायोग्रगम् सहोदानिगतगम् हुवेम उपयामगृहेदोषेन्द्राय त्वा मरुत्पदयेषदेयो निरिन्द्राय त्वा मरुत्पदे इन्द्रमरुत्पयमायथाचार्याते अभिवसुदस्य तव प्रणेते तव षोडशम् मन्नानि वासन्ति कवयस्तु यज्ञाः उपयामगृहे लोकेन्द्राय त्वा मरुत्पदमेषदेयोरिन्द्राय त्वा मरुत्पदे मरुत्वागम् इन्द्रविषभोरणाय विभासो मनस्पृथम् मदाय आदिञ्जस्पजठये मद्भवोर्म्यन्तकम् राजा च प्रतिवस्तुतानाम् उपयामगृहे दोषेन्द्राय त्वा मरुत्पद एषदेयोरिन्द्राय त्वा मरुत्पदे महागुङ्गिन्द्रोयवोचसा पर्जन्यो वृत्तिमागुञ्जिव सोमेयर्भत्सस्य वावृधे उपयामगृहे दोषि महेन्द्राय त्वेषदेयोर्महेन्द्राय त्वा महागुङ्गिन्द्रो निर्वदाचर्षणे प्रावृतद्विवर्हामिनस्सहोभिः अस्मद्रियग्वावृधे वीर्यायोरपृथस्कर्तृभिर्भूत् उपयामगृहे दोषि महेन्द्राय त्वेषदेयोर्महेन्द्राय त्वा कदाचनस्तरेण शिरेन्द्रशस्त्रसि दारुषे उपोपेन्मघवन्भोजयन्न चेदानम् देवस्य पृच्छते उपयामगृहे दोष्यादित्येभ्यस्त्वा कदा जनप्रयच्छस्तुभे निपासि जन्मनि तुलीयादित्यसवनन्दैन्द्रियमातस्थामृतम् दिवि यज्ञो देवानाम् प्रत्यपि सुम्नमादित्यासो भवतामृषयन्तः आवोर्वाचे सुमतिर्वृत्यासगृह्माश्चिद्यापरिभोवित्तलासते विवस्वादित्येषते सोमपीठस्तेन मन्दस्मदेन तृप्यनृप्यास्मदे वयन्तर्पयिता रोया दिव्या वृष्ट्यस्तया श्रीणामि वाममद्यसवितर्वामविश्वो दिवे दिवे वामस्मभ्यगुंसावीः वामस्य हि क्षयस्तेव भोरे रया धिया वामभाजस्याम उपयामगृहे दोषि देवाय त्वासवित्रे अलब्धेभिः सवितः पायुभिष्मकम् शिवेभिरद्य परिपाहि नागयम् हिरण्यजग्वस्तु पिता जलव्यसे रक्षामागर्नाघरकम् सगीषत उपयामगृहेतोऽसि देवाय त्वा सवित्रे हिरण्यपाणिभूतये सविता रमुपक्वये स चेत्त्वा देवतापदम् उपयामगृहेतोऽसि देवाय त्वा सवित्रे सुशर्मादिप्रतिष्ठाना बृहदक्षेण मगेशदेयोभ्यस्त्वा देवेभ्यः बृहस्पतिसुदस्तजगिन्दो पत्रे वन्दम् ग्रहम् गृह्णाम्यग्नेवा सोमम् पिबस्वाः हरय
ేజస్పదేజస్పదే ఉత్తిష్టన్నోజసా సహ పీత్వా శిప్రే అవేపయ సోమమింద్రశమో సుతం ఉపయామగృహేదోసేంద్రాయత్తోజస్పదేజదేయోరింద్రాయత్తోజస్పదే ధరణిర్విశ్వదర్శదార్జోనిష్కృతశిశూర్యాభ్రాజస్పదేయోనిశూర్యాభ్రాజస్పదే ఆప్యాయ సమవిందమసమవిశ్వాభిరోధిభవాన సప్రథస్తమ ఈయుష్టేజే పూర్వదరామవశ్యం గచ్ఛందే ముషతం మర్త్యాసః అస్మాభిరో న ప్రతిచక్ష్యా భూతో తేయందియ అపరేషు పశ్యాన్ జ్యోతిష్మదేం ద్వాసాదయామి జ్యోతిష్కృతం ద్వాసాదయామి జ్యోతిర్విదం ద్వాసాదయామి భాస్వదేం ద్వాసాదయామి జ్వలంతేం ద్వాసాదయామి మల్మలాభవందేం ద్వాసాదయామి దీప్యమానాం ద్వాసాదయామి లోచమానాం ద్వాసాదయామ్యజస్రాం ద్వాసాదయామి బృహజ్యోతిషం ద్వాసాదయామి బోధయంతేం ద్వాసాదయామి జాగ్రతేం ద్వాసాదయామి ప్రయాసాయ స్వాహ యాసాయ స్వాహ వ్యాసాయ స్వాహ సంయాసాయ స్వాహ జ్యాసాయ స్వాహ వ్యాసాయ స్వాహ శుచే స్వాహ శోకాయ స్వాహ తప్యత్రయే స్వాహ తపదే స్వాహ బ్రహ్మహత్యాయే స్వాహ సర్వస్మయే స్వాహ చిత్తగం సంతానేన భవై యజ్ఞారుద్రం వలిం నామ శమయజ్ఞస్థూల హృదయేనాగ్నిగం హృదయేన రుద్రం లోహితేన సర్వం మదస్నాభ్యాం మహాదేవ మందపార్శ్వేనౌషిష్ఠమనగం శింగేన గోష్యాభ్యాం ఆదిష్టవృత్తహందయుక్తాదే బ్రహ్మణా హరే అర్వాచే నగుంసుదేవనో గ్రావాగృణోదు భగ్నునా ేంద్రాయ షోడశిరేంద్రాయోషిణే ఇంద్రనిర్ధరే మహతో ప్రతిషష్టవృషీణ స్తుతిరుపయజ్ఞం చ మానుషాణేంద్రాయ షోడశిణేషయోరింద్రాయ షోడశిణే అసామి సోమ ఇంద్రదేశమిష్టవాగహి ఆత్మా ప్రణక్తిజయోస్తుంద్రాయ షోడశిరేషయోరింద్రాయ షోడశిరే సర్వస్ ప్రతిశీవ దేహోస్తాధిత శోమాస్మే సుషదా భవయచ్చాస్మే శర్మ సప్రథా ఉపయాగృహేదోసేంద్రాయ షోడశిరేషయోరింద్రాయ షోడశిరే మహాగమ్యేంద్రో వజ్రబాహు షోడశీ ధర్మ యచ్చతు స్వస్తినా మఘవాకరో సుహంతు పాప్మానయ్యోస్మాన్ ద్వేష్టి ఉపయాగృహేదోసేంద్రాయ షోడశిరేషయోరింద్రాయ షోడశిరే సజోషాయింద్రసగణో మరుభ్య సోమం వివృత్రహంశూర విద్వాన్ జగిషత్రోగం రమమృథో నస్వాధాభయం కృణి విశ్వతో నః ఉపయామృహీదోసేంద్రాయ షోడశిరేషయోరింద్రాయ షోడశిరే ఉదిత్యం జాతవేదసం దేవం వహంతి కేతవః ఋషయ విశ్వాయ సూర్యం చిత్రం దేవానాముదగాదనేకం చక్షుర్మిత్రస్య వరుణస్యాగ్నేః ఆప్రాద్యావా పృథివీ అంతరిక్షకం సూర్య ఆత్మానగరస్తస్సుషశ్చ అగ్నేమయ సుపథారాయే అస్మాన్ విశ్వాని దేవ వైనాని విద్వాన్
योऽभ्यस्मद्युहुराणमे नो भूयिष्ठाम् ते नव मुक्तिम् विधेम इदम् गच्छतु पदरूपेण वो रूपमभ्यैर्विमयसा वयः तुथो वो विश्ववेदाभिभजतु परिशिष्टे अधिनाके एतत्ते अग्नेराधरैति सोमच्युदन्तम् मित्रस्य पथा नयर्तस्य पथा प्रेतचन्द्रदक्षिणा यज्ञस्य पथा विदारयन्ते ब्राह्मणमध्यलाभ्यातपृथिवारेण विद्रमन्तम् पैतृमत्यगम् सुधातुदक्षिणम् विश्वभ्यन्तरिक्षम् यदस्वदस्यैरस्मद्दा देवत्रागच्छत मधुमदे प्रदातारमाविशदा नमः यास्मान् देवया पथेत सुकृता लोके सीदतन्नः सज्ञस्कृतम् धाता राजस्य विदेदञ्जुषन्तम् प्रजापदर्निषिभजन्नो अग्निः पुष्पा विष्पः प्रजयादगम् रधानो यजमाना यद्रविणम् दधातु समीन्द्रणो मनसा नेभिगोभ्यस्तगम् सोऽभिर्मघः सर्गस्वस्त्या सम् ब्रह्मणा देवकृतम् यदस्ति सम् देवानागम् सुभत्या यज्ञयानाम् सम्वर्चसापयसा सन्दनाभिरगन्महि मनसा सगम् शिवेन त्वष्टामात्र परिवक्रणो तनुमाष्टु तनुभो यद्विलिष्टम् यदद्यत्वा प्रयति यज्ञे अस्मिन्नग्ने होतारमवृणेमयीह ऋधगया ऋधकुता समिष्ठा प्रजाननयज्ञमुपयाहि विद्वान् स्वगावो देवाः सदनमकर्मयः जग्मधवने तञ्जुषाणाः यक्षिवागुंसः पपिवागुंसश्च विश्वेऽस्मे धत्तवसवो वसूनि यानावहवशतो देवदेवान्तान् प्रेरयस्मे अग्ने सधस्थे महमाना भरमाना हवेगम् शिवसम् धर्मम् दिवमातिष्ठतानो यज्ञयज्ञम् गच्छ यज्ञपदिम् गच्छ स्वायोनिम् गच्छ स्वाहैषते यज्ञो यज्ञपदे सहसोक्तवाकः सुवीर स्वाहा देवा गातुमिदो गातुम् विद्वा गातुमिदमनधस्पद इमम् नो देवदेवेषु यज्ञज्ञ स्वाहा वाजि स्वाहा वातेधाः ृगुंभिराजावरुणश्चकारसौर्यायमन्थामङ्गेतवाहो अपदेपादार्पध्यादवेकृतापभक्ता हृदयाभिधश्चित् शरन्ते राजन् भिडजः सहस्रमुर्वेगम्भीरासुमधिष्ठे अस्तु बाधस्पद्वेषो निर्वजिम्बराजे कृतम् चितेन प्रमुध्यस्मत् अभिष्ठितो वरुणस्य पाशोऽज्ञेरनेकमपाविवेश अवाहन्नवाप्रतिरक्षण सूर्यन्तमेदमे समिधै यक्ष्यग्ने जग्वाघृतमुच्चरण्येत्समुद्रे ते हृदयमप्सन्तः सन्ताभिसन्तोषधीरुतापो यज्ञस्य त्वा यज्ञपते हविर्भिः सोक्तवाके नमो वाके विधेमावपृथनिजम् गुणनिचेरसुनिजम् गुणावदेवे देवकृतमेणोर्मर्त्यकृतमुरोरानो देवऋषस्पाहि सुमित्राणापवोषधयः सन्तु दुर्मित्रास्तस्मै भूया सुर्योऽस्मान् वेत्रियम् च वयम् दृष्मो देवीरापयेष भो गर्भस्तम् भः सुप्रीरघुम् सुभृतमगन्म देवेषुणः सुकृतो प्रतिजितो वरुणस्य पाश प्रत्यस्तो वरुणस्य पाशयेधोऽस्येधिषेमहि समितसितेजोऽसितेजो मयुधे जपो अन्वचारिषकम् रसेण समधृक्ष्महि पयस्वागुम् अग्न आगमन्त्रम् मासगम् सृजवच्चसा यस्त्वा हृदा गीरिनामन्यमानो मर्त्यम् मर्त्यो जोहवीरि जातवेदो यशो अस्मातु धेहि प्रजाभिरग्ने अमृतत्वमस्याम् यस्मै त्वरम् सुकृते जातवेदमुलोकमग्ने गृणवस्योनम् अश्विनकम् सपुत्रिणम् वीरवन्तम् गोमन्तकम् वयुन्नशते स्वस्ति त्वे सुपुत्रशपसो धृत्रम् कामकादयः मत्वामिन्द्रातिरिच्यते मुक्षमुक्षे सोम इन्द्रम् ममादनीथे नीथे मघवानगम् सुतासः यदीकम् सबाधः पितरन्न पुत्राः समानरक्षा अवसे हवन्ते
अग्नेरसे न तेजसा जातवेदो विलोचसे रक्षोहामी भचातनः अपो अन्वचारिषपुंरसे न समसृक्ष्महि पयस्वागुम् अग्रागमन्तम् मासगुम् सृजवत्यथा वसुपतिरिगमस्यग्ने विभावसुः श्यामते सुभतापि त्वामग्ने वसुपतिम् वसूनामभिप्रमन्ते हृदयेषु राजन् वजावाजम् वाजयन्तो जयेमाभिश्यामवृत्सतेर्मत्यानाम् त्वामग्ने वाजसातमम् विप्रावर्धन्ति सुष्ठुतम् सनोरासुवीर्यम् अयम् नो अग्निर्वलिवकृणाद्वयम् मृधः पुरये दुःप्रभिन्दन् अयगुम् शत्रोऽहम् जयतु चर्षानोऽयम् वाजम् जयतु वाजसातौ अग्निनाग्निस्तमिध्यते हयद्रिहपतिर्युवा हव्यवाद्युक्वास्यः त्वग्निह्यग्ने अग्निना विप्रो विप्रेणसाम् सदा सखा सख्यासमिध्यते उदरग्ने सुदयस्तव विज्योतिषा संयत्ता आसन्ते देवा विजयमुपयन्तोऽग्नौ भामम् वसु संयदशते नमुना भविष्यधेरिनाधेष्यन्ते निरन्यकामयधेनाक्रामत्तद्देवा विजित्या वरुत्समाना अन्वायन्तनस्य सहसादित्सन्दसोदेत्यदोदेत्तद्रुद्रस्य रुद्रत्तम् यदश्वशीयतद्रजतकम् हिरण्यमभवत्तस्मात् जनकम् हिरण्यमदक्षिण्यमसृजगम् हिगभरिषिदादिपुरासरम्बत्सराग्निहृदम् दिगस्माद्बर्हिषिणयजगुम् स्वाग्निरब्रवेद्भाग्यसान्यथवमिदमिति पुनराधेयन्ते केवलमित्यब्रुवन्नद्धवत्खलु स इत्यब्रवेद्यमद्देवत्यमग्निमादधाता इति तम् पूषाधत्तेन पूषाध्नात् तस्मात् ोष्णाः पशवगुच्छन्ते तम् द्रष्टा धत्तदेन त्वष्टाध्नात् तस्मात् त्वाष्टाः पशवगुच्छन्ते तम् मनुराधत्तदेन मनुराध्नात् तस्मान् मानव्यः प्रजा उच्यन्ते तम् धाता धत्तदेन धाताध्नात् संवत्सरो वे धाता तस्मात् संवत्सरम् प्रजाः पशवो न प्रजायन्ते जगेवम् पुनराधेयस्यर्ध्यम् वेदर्धात्येव यो सेवम् बन्धुताम् वेदबन्धुमान् भवति भागधेयम् वाग्निराहिरैक्षमानः प्रजाम् पशो नैजमानस्योपदोद्रावोद्वास्य पुनराधीत भागधेयेनैवैन गुण्डमर्थयत्यथो शान्तिरेवास्येषा पुनर्वस्वो राधीतैतद्वै पुनराधेयस्य नक्षत्रय पुनर्वसो स्वायामेवैनम् देवतायामाधाय ब्रह्मवर्चसे भवति दर्भेरादधात्ययादयामत्वाय दर्भेरादधात्यध्यगेवैनमोषधेभ्यो मरुध्याधत्ते पञ्चकपालः पुरोणासो भवति पञ्चमारुषवरुषोऽध्यगेवेन मरुध्याधत्ते यज्ञम् पशूनपतियोऽग्निमुद्वासयते पञ्चकपालः पुरोणासो भवति पान्तो यज्ञः पान्ताः पशवो यज्ञमेव पशूनवरुन्धे वीरः वागेत देवानाम् योऽग्निमुद्वासयते न वागेतस्य ब्राह्मणार्ताय पुरान्नमक्षन् पङ्को याज्यानुवाक्या भवन्ति पान्तो यज्ञः पान्तः पुरुषो देवानेव वीरन्यदपदायाग्निम् पुनराधत्ते शताक्षरा भवन्ति शतायः पुरुषः शतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति यद्वाग्निराजितो नर्ध्यते जायो भागते यन्निकामयमानो यदाग्नेयकम् सर्वम् भवति दैवास्यर्ध्यः संवायेतस्य गृहे वाक्सृज्यते योऽग्निमुद्वासयते स वाचकम् सकम् दृष्टान् निजमानय
राजेश्वरो न परा भवितोर्विभक्तयो भवन्ति वातो विधृत्ते यजमानस्यापरा भावाय विभक्तिम् करोति ब्रह्मैव तद खलु यथा वामम् वसु विविधानो गूहति तादृगेव तदग्निम् प्रतिष्ठकधन्यराह यथा वामम् वसु विविधानो प्रकाशम् जिगमिषति तादृगेव विभक्तिमुक्त्वा प्रयाजेन पठत्करोत्यायतना देवनैति यजमानो वै पुरोडाशः पशवनेते आहुतीयदपितः पुरोडाशमेते आहुती जुहोति यजमानमेव भजतः पशुभिः परिगृह्णाति चतयजस्सम्भृत सम्भार इत्याहुर्न सम्भृत्याः सम्भार न यजः कर्तव्यमित्यथो खलु सम्भृत्यादेव सम्भारात् कर्तव्यम् यजो यज्ञस्य समर्थे पुनर्नष्टतोरथो दक्षिणा पुनरस्योतम् वासः पुनरत्सृष्टो नद्वान् पुनराधेयस्य समर्थे सप्तते अग्ने समिधः सप्त जिह्वा इत्यग्निहोत्रम् जुहोति यत्र यत्रैवास्यन्यत्नम् तदगेवैनमवरुन्धे वीरः वा एष देवानाम् योऽग्निमुद्वासयते तस्य वरुण एव नयादाग्निवारणमेकादशकपालमनुर्वपेद्यम् चैवहम् नियश्चाश्रम् नयातौ भागधेयेन प्रेणादिनार्तिमार्च्छति यजमानः भूमिर्भूम्नाभ्योर्वरिणान्तरिक्षम् महित्वा उपस्थयते देव्यदि देव्यमन्नादमन्नाद्यायादधे आयङ्गाः प्रश्निरक्रमेतसनम् मातरम् पुनः वितरम् च प्रयम् सुवः त्रिपुंशब्दामयिराजदिवात्पदङ्गायशिश्रिये प्रजस्यवाग्निभिः अस्य प्राणादपानत्यन्तश्चरदिवाचना यक्ष्यन्महिषः सुवः क्रुद्धः परोपमन्युनायदवर्त्या सुकल्पमग्नेतत्तव पुनस्तोद्दीपयामसि यत्ते मन्यपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मनोर्ज्योतिर्जुषदामाद्यम् विच्छिन्नम् यज्ञकम् समिमम् दधातु बृहस्पतिस्तनुगामिमह्नो विश्वे देवायमादयन्ता सप्तते अग्ने समिधः सप्त जिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो नेरापृणस्वाभृतेन पुनरोर्जानिवर्तस्व पुनरग्न इषायुधा पुनर्नः पाहि विश्वतः सहैर्यानिवर्तस्वाग्ने पिम्बस्वधारया विश्वप्सुया विश्वतस्परि लेकस्य लेकस्सु लेकस्तेन आदित्या आद्यम् जुषाणाभियन्त केतस्य केतस्सु केतस्तेन आदित्या आद्यम् जुषाणाभियन्तु विवस्वाकम् अदितिर्देवजोजुस्तेन आदित्या आद्यम् जुषाणाभियन्तो भूमिर्भूम्नाद्योर्वरिणेत्याहाशिशैवेन माधत्ते सर्पा वेदीर्यन्तो मन्यन्तरङ्कसर्णेरः काद्रवेयो मन्त्रमपश्यत्तदो वेदे देर्नास्तनुरपाभ्यगतर्पदाद्विजारिभ्यर्गार्हवत्यमादधादि पुनः नवमेवेन मजनम् कृत्वा धत्तेऽथो भूतमेव पृथिवी मन्नाद्यन्नापानमत्सैतम् मन्त्रमपश्यत् ततो वेतामन्नाद्यपानमद्यत्सर्पराय गिरारिग्निर्गार्हवत्यमादधात्यन्नाद्यस्यावरुध्या अथो अस्यामेवैनम् प्रतिष्ठितमाधत्ते यत्वा क्रुद्धः परोपमेत्याहापन्नुत एवास्मैतः पुनस्तो दीपयामधीत्याह समिन्धगेवैनम् यत्ते मन्यपरोक्तस्येत्याह देवताभिरेवैनकम् सम्भरति विभागेतस्य यज्ञश्चिद्यते योऽग्निमुद्वासयते बृहस्पतिवर्चोपतिष्ठते ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैव यज्ञकम् सन्दधाति विच्छिन्नम् यज्ञकम् समिमम् दधात्विद्याह सन्दत्ते विश्वे देवा इहमादयन्तामित्याह सन्दत्तैव यज्ञम् देवेभ्योऽनुदिशति सप्तते अग्ने समिधः सप्त जिह्वा इत्याह सप्त सप्त
तदै सप्तधाग्नेः प्रियास्तनुवस्तारेवावन्धे पुनरोर्जातमरय्येतमाहुतेजुहोर्जमानमेवोर्जातरय्या च भयरः परिगृह्णात्यादित्या वा अस्माल्लोकादमल्लोकमायन्ते पुष्पल्लोकेभ्य दृश्यन्त इमल्लोकम् पुनरभ्यवेत्कार्तिमाधारीतानोमानयोस्तान्ते तु वर्गम् लोकमायनयः पराचीनम् पुनराधेयादग्निमादधीतेतान् होमाञ्जुहुयाज्ञामेवादित्यारिद्धिमाध्रुवन्तामेवध्वनोति वयप्रयन्तो अध्वरम् मन्त्रम् वोचे माग्नये आरे अस्मे च शृण्वते अस्य प्रत्नामनद्युतकम् शुक्रम् दुःख्रे अक्रयः वयः सहस्रसामृषिम् अग्रेमोर्धादिवक्कपदः पृथिव्या अयम् अपागम् रेतागम् श्रियन्वति अयमिह प्रथमोऽधाय भ्रातृभिर्होतायिष्ठो अध्वरेष्वेद्यः यमप्रवानाभृगवो विरुचिर्वणेषु चित्रम् विभुवम् विषे विषे उभावामिन्द्राग्ने आहुवद्भ्या उभारातस्यभवादयध्यैः उभादातारा विषागम् रगेणामुभावाजस्य सातये हुवेवा अयम् देयो निर्ऋत्वयो यतो जातो अरोचथाः पञ्चानन्नग्नारोहासानो वर्तयालयम् अग्नायोगम् शिपवसः सुवार्जमिषञ्चनः आरे पाधस्वदुच्छुना अग्ने पवस्वस्वपा अस्मे वर्चस्वीर्यम् तथत्वोषकम् रयम् मयि अग्ने पावकलोचिषा मन्द्रया देवजिह्वया आ देवानलक्ष्यक्षित पुनः पावकदीर्योऽग्ने देवागमिघावः उपयज्ञकम् हविश्चनः अग्निशुचौ व्रतमश्रुचर्वे प्रश्रुचः कविः शुचीरोचताहुतः उदग्ने श्रुयस्तव शुक्राभ्याजन्तजीरते तव ज्योतिगश्यर्चयः आयुर्दाग्नेस्यायुर्मेधेहि वर्चोदा अग्नेऽधिवर्चो मे देहि तनुपा अग्नेऽसि तनुवम् मे वाक्यज्ञेयन्मे तनुवाहूनम् तन्महापृणचित्रावसो स्वस्तिते पारमशीयेऽन्धानास्त्वाश्रयङ्गिमन्तः समि धीमहि वयस्पन्द वयस्कृतयस्पन्दयस्कृतकम् सुवीरासो अदाभ्यम् अग्नेतपत्रदम्भनम् वर्षिष्ठे अधिनाके सन्त्वमग्ने सूर्यस्य वर्चसागथा समृषीणागस्तु तेन सम्प्रियेण धाम्ना त्वमग्ने सूर्यवर्चासितम् मामागृषा वर्चसा प्रजया सृजा सम्पश्यामि प्रजा अहमिड प्रजसो मानवीः सर्वा भवन्तु न गृहे अम्भस्ताम्भो वो भक्षीयमहस्तमहो वो भक्षीयतःस्ततहो वो भक्षीयोर्जस्थोर्जम् वो भक्षीयदेवतेरमध्वमस्मिल्लोकेऽस्मिन् गोष्ठेऽस्मिन् क्षयेऽस्मिन् यो नाभिहैवस्ते तोमापघातभक्वेर्मे भूयास्तदकम् हिराधि विश्वरूपी रामोर्जा विषागौ भक्त्येन राजस्पोषेण सहस्रपोषम् वः पुष्यासम्मयि भोरा श्रयन्ता उपत्वाग्ने दिवे दिवे दोषावस्तर्धिया वयम् नमो भरन्तयेवसि राजन्तमध्वराणाम् गोपामृतस्य दीदिविम् वर्धमानग्निस्वेदमे सनप्पितेव सूनवेऽग्ने सोपायनो भव रचस्वानस्वस्तये अग्ने त्वन्नो अन्तमः उतत्राता शिवो भवव रुच्छः सन्त्वासोजिष्ठदीदिवः सुम्नाय नूनमेमहे सखिभ्यः वसुरङ्गवसुश्रवाः अक्षानक्षद्युमत्तमो रयिन्दाः ऊर्जावः पश्याम्योर्जामापश्यत राजस्पोषेण वः पश्यामि राजस्पोषेण मा पश्यते राष्ट्रमधुकृतस्यो नामाविशते रामदः सहस्रपोषम् वः पुष्यासम्मयि भोराय श्रयन्ता
तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सोमानग्विस्तरणम् कृणगे ब्रह्मणस्पते कक्षीवम् दल्यौ शिजम् कदा जनस्तरीरसिनेन्द्रसश्चसि दासुषे उपोपेन्नुमघवन्भूयिन्नु देदानम् देवस्य पृच्छते परित्वाग्नेपुरम् वयम् विप्रगम् सहस्य धीमहि जगर्णम् दिवे दिवे भेत्तारम्भम् गुरावदः अग्ने गृहपदे सुगृहपदान्मया गृहपदिना भूयातकम् सुगृहपदमया त्वम् गृहपदिना भूयाः शतकम् हिमास्तापाशुषमाशासे पन्तवे ज्योतिष्पदेन्तापाशुषमाशासे मुष्मै ज्योतिष्पदे अयज्ञो वायजो सामोपप्रयन्तो अध्वरमित्याहस्तोममेवास्मै युनक्तिपेत्याह प्रजा वै पशवमुपेमम् लोकम् प्रजामेव पशो निमम् लोकमुपेत्यस्य प्रत्रामनुद्युतमित्याह सुवर्गो वै लोकप्रत्रः सुवर्गमेव लोकनम् समारोहत्यज्ञर्मूर्धादिवः प्रकुलित्याह मूर्धानमेवैनकम् समानानाहङ्करोत्यथो देवलोका देवमनुष्य लोके प्रतिष्ठत्ययमिह प्रथमोधायि धातृभिरित्याह मुख्यमेवेदम् करोत्युभावामिन्द्राग्ने आहुवध्यायित्याहौ जो बलमेवावरुन्धेयन्ते यो निर्धित्वयित्याह पशवो वैरयः पशो नैवावरुन्धेरद्भिरुपतिष्ठते भद्वारतवरुष्वेव प्रतिष्ठति षद्भिरुत्तराभिरुपतिष्ठते द्वादश सम्पद्यन्ते द्वादशमासाः संवत्सरः संवत्सर एव प्रतिष्ठति यथा वै पुरुषो श्वोगोर्जीर्यत्येवमग्निराहितो जीर्यति संवत्सरस्य परस्ताग्निपावमानेभिरुपतिष्ठते पुनर्नवमेवैनमिरम् करोत्यसो गुणात्येवोपतिष्ठते योग एवास्यैषोपतिष्ठते नम एवास्यैषोपतिष्ठते याश्नैवास्यैषोपतिष्ठते यथा पापी यान् श्रेयसाहृत्य नमस्यति तादृगेव तदा युर्दाग्ने श्रायुर्मे देहेत्याहायुर्दाख्येदवच्चोदाग्ने दिवच्चो मे देहेत्याहवच्चोदाख्येशतनोपा अग्नेषु तनुवम् मे बाह्येत्याहतनोपाख्येषोऽज्ञेयन्मे तनुवा पूर्णम् तन्मा प्रणेत्याहयन्मे प्रजायै पशूना मूलम् तन्महापूरय दिवा वै तदा हरित्रावधो स्वस्तिते पारमशीयेत्याहरात्रे चित्रावसुरव्युष्टैवावेदस्यै पुरा ब्राह्मणाभिषुर्व्युष्टिमेवावरुन्ध इन्धानास्त्वा सदङ्गिमादित्याहशदाय पुरुषशतेन्द्रियायुष्येवेन्द्रिय प्रतिष्ठत्येषा वै सूर्मे कन्नकावत्ये प्रजाहस्म वै देवासुराणागम् शतभागस्पृगम् हन्द्रियरेतया समिषमादशा दिवज्रमेवेतच्छदग्नेञ्जयमानो भ्रातृव्याय प्रहरति स्मृत्या अशम्बट्कारकम् सन्तमग्ने सूर्यस्य वर्चसागसा इत्याहैतत्वमसीतमहम् भूया समिति वादेतदाहत्वमग्ने सूर्यवर्चासेत्याहाशिषमेवैतामाशासे सम्पश्यामि प्रजा अहमित्याहयावन्दनेव ग्राम्या पशुभस्तानेवावरुन्धे भस्ताम्भो वो भक्षीयेत्याहाम्भोक्येतामहस्तमहो वो भक्षीयेत्याहमहोक्येतासहस्तसहो वो भक्षीयेत्याहसहोक्येतावोर्जस्थोर्जम् वो भक्षीयेत्याहोर्जोक्येतारेव धीरमध्वमि त्याह पशवो वै रेवदे पशोरेवात्मन्द्रमयदेवस्तेतो मापघातेत्याह ध्रुवा देवैनानपगाः कुरुत इष्टकचिद्वा अन्याः पशुचिदन्यः सकम् हितासि विश्वरूपेति वत्समभिवृषत्युपैवेन धत्ते पशुचिदमेनम् कुरुते प्रमायेषोऽस्माल्लोकाच्यवधेयाः वनीयमुपतिष्ठते कार
कालिकमत्यमुपतिष्ठतेऽस्मिन्नेव लोके प्रतिष्ठत्यथो कालिकमत्यालैव निह्नते गायत्रीभिरुपतिष्ठते तेजो वे गायत्री तेजगेवात्मम् धत्ते सोऽयतेतन्त्रिचमन्वाहसन्तत्ते कालिकमत्यम् वाहद्विपादो वीरा प्रजायन्ते जगेवम् विद्वान् दिवदाभिर्गालिकमत्यमुपतिष्ठत आस्य वीरो जायत भूर्जावः पश्याम्योर्जामावश्यतेत्याहासिषमेवैतामासास्ते तत्सवितुर्वरे नैत्याह प्रसोक्ते सोमानग्रस्मरणमित्याह सोमवीतमेवावरुन्धे गृणहि ब्रह्मणस्पद इत्याह ब्रह्मवत्यतमेवावरुन्धे कदा जनस्तरेरसीत्याह नस्तरे गुम् रात्रिम् वसति एवम् विद्वानग्निमुपतिष्ठते परित्वाग्ने पुरम् वयमित्याह परिधिमेवेदम् परिदधायस्कन्दायाग्ने गृहपद इत्याह यथायदेवेतच्छतकम् हिमायित्यागशतम् त्वा हेमन्तानिन्धिलेय दिवावेदताः पुत्रस्य नाम गृह्णात्यन्नादमेवेनम् करोजितामाधिषमासाचेतन्तभे ज्योतिष्पदेविनिर्ब्रूयाद्यस्य पुत्रो जातस्यात्तेजस्तेवास्य ब्रह्म वर्तते पुत्रो जायते तामाभिषमाशासे मुष्णे ज्योतिष्पदेविनिर्ब्रूयाद्यस्य पुत्रो जातस्यात्तेजगेवास्मिन् ब्रह्म वर्तनम् दधाति अग्निहोत्रञ्जुहोदियदेव किञ्च यजमानस्य स्पन्दस्यैव तद्रेतस्मिञ्चति प्रजनने प्रजननयम् हि वाग्निरथौषधीरन्तगतादहदितास्ततो भूयते प्रजायन्ते यच्छायञ्जुहोदिवेदेव सच्छिञ्चति प्रैव प्रातस्तनेन जनैरतिरेतस्विक्तन्नत्वष्ट्राविकृतम् प्रजायते यावच्छो वेदेतदस्विक्तस्य त्वष्टारूपाणि विकरोति तावच्छो तत्प्रजायत एकवेदैर्यस्तष्टायोगिरुते भग्नेभिरुपतिष्ठते रेतस देव सिक्तस्य पुरुषो रूपाणि विकरोति स प्रैव जायते श्वश्व भूयान् भवति एवम् विद्वानग्निमुपतिष्ठते हद्देवानामासेद्रात्रिरसुराणाम् ते सुरा यद्देवानाम् वित्तम् वेद्यमासे तेन सह रात्रिम् प्राविशन्ते देवाहीना अमन्यन्तते पश्यन्नाग्नेयीरात्रिराग्नेयाः पशवजिवमेवाग्निग्रस्तवामसनस्तुतः पशून् पुनर्दास्यतीतिमस्तु भान्सरेभ्यस्तुतो रात्र्याद्यः पशोन्निराभ्यत्रे देवाः पशोन् गृत्वा कामागम् अकुर्वदय एवम् विद्वानग्निमुपतिष्ठते पशुवान् भवत्यादित्यो वा अस्मान्लोकादमल्लोकमये स्वामल्लोकम् गत्वा पुनरिमल्लोकमभ्यध्यायत्स इमल्लोकमागत्य मृत्योरनिभेन्मृत्युसंयदयवक्षयल्लोकस्वामन्यतेममेवाग्निग्रस्तवामि समासुतस्तु वर्गम् लोकम् गमयिष्यतीति सोऽग्निमस्तौत्सयेनग्निस्तुतस्तु वर्गम् लोकमगमयद्य एवम् विद्वानग्निमुपतिष्ठते तु वर्गमेव लोकमे सर्वमाजरेत्यभिवायेषो ोहतिष्ठते यथा खलु मे श्रेयाभ्यारूढः कामयते तथा खलो जिनग्रमुपतिष्ठते न प्रातस्य गृहिणक्तम् व्रजानि सृज्यन्ते रहस्ये जागश्च पापी जागश्चाधाते ज्योतिर्वा अग्निस्तमोदाध्यन्नग्रमुपतिष्ठते ज्योतिषैव तमस्करत्युपस्थे योऽग्ने ्यान्वैरोहरहराधृत्याथैनैयाचैन् वै तमुपाक्षत्यसरो देवानहरहर्याजिष्यतेन्वस्थेयो सोकल्माहुराशिषेवैनैनिजमानो यजदयेत्येषा खलु वा आहिताग्ने राजेत्यग्निमुपतिष्ठते तस्मादुपस्थेय प्रजापति पशूनसृजते वृत्ताहोरात्रे प्राविशन्तान् छन्दोभिरन्वविन्दध्यक्षन्दोभिरुपतिष्ठते स्वमे
्यस्तेत्याहुर्योहरहरुपतिष्ठदयितिजोवाग्निम् प्रत्यङ्गपतिष्ठते प्रत्ययन मोषधियः पराङ्गविष्टम् प्रजया पशुभिरेतिकपातुर्यम् गिवोपतिष्ठयमैनम् प्रत्योषजन विष्पम् प्रजया पशुभिरेति मम नाम प्रथमम् जातवेदः पिता माता च तथर्यदग्रे त्वम् विभिः पुनरामदेतोऽस्तवाहम् नाम घराण्यग्ने मम नाम तव जातवेदो वाससि इव विवसा नौ ये च रामः आयुषे त्वम् जीवसे वयम् यथा यथम् विपरितथावहे पुनस्ते नमोऽग्नये प्रतिविद्धाय नमो नाधिष्ठाय नमः सम्राजे अषाढोराज्ञर्बृहद्वया विश्वजित्सहम् जस्येष्ठो गन्धर्वः त्वत्पितारो अग्ने देवास्त्वामाहुदयस्त्वद्दिवाचनाः समम् मामायुषाभङ्गौ भक्तेन सुहिते माधाः अयमग्निश्रेष्ठतमोऽयम् भगवत्तमोऽयगुम् सहस्रसातमः अस्मा अस्तु सुवीर्यम् मनोज्योतिर्द्युषतामाज्यम् विच्छिन्न यज्ञकम् समिबन्दधातु यानिष्टावृषतो निमृतश्च ताः सन्दधामि हविषा धृतेन पयस्पते रोषधय पयस्पद्धेरुधाम् पयः अपाम् पयसो यद्पयस्ते नमामिन्द्रसकम् सृज अग्नेय व्रतम् चरिष्यामि तच्छगेयम् तन्मे राध्यताम् अग्निकुम्भोतारमिघलकुम्भवे देवानिहयामहे आयन्तु देवाः सुमनस्य माना वियन्तु देवा हविषो मे अस्य कस्त्वायिनक्तिसत्त्वायिनक्तुयानि धर्मे कपालान्निव जिन्वन्ति वेषसः ओष्णस्तान्यप भृज इन्द्रवायूमुञ्चताम् अभिन्नो धर्मो जीरदानुर्यदास्तदगम् पुनः युग्मावेभ्यः परिचयश्च सर्वे यज्ञश्चायुरनुसञ्चरन्ति त्रयस्त्रिकम् शतन्तमो ये विरत्रिरे इमम् यज्ञस्पृथया ददन्ते तेषाः छिन्नम् प्रत्येतत्तथा विश्वाः धर्मो देवागुम् अप्येयु वैश्वानरो न भूत्या प्रयातु परावतः अग्निरुक्षेण वाहसा ृतावानम् वैश्वानरमृतस्य ज्योतिषस्पतिम् अजस्रम् धर्ममीमहे वैश्वानरस्य कुन्दनाभ्यो बृहदपि नातेकस्वमस्यया कविः उभागरा महयन्नजायताग्निर्द्या वा पृथिवी भूरिरेतसा पृष्टो दिविपृष्टो अग्न्यपृथिव्याम् पृष्टो विश्वावोषधीरावेश वैश्वानरस्य रहसा पृष्ठो अग्निस्तनोति पादरिषः पादुनट्टम् जातो यदग्ने भुवनाव्यक्ष्य पशुम् न गोपालिर्यः परिध्वा वैश्वानरब्रह्मणे विन्दगातिम् यूयम् पादस्वस्तिभिस्तदा नः त्वमग्ने शोचिषा शोषु चाढारोदसी अभृणा जायमानः त्वम् देवागुमभिधस्तेरमुञ्जो वैश्वानरजातवेदोमहित्वा अस्माकमग्ने मघवत्सुधारजानामिक्षत्रमजलगम् सुवीर्यम् वयम् जयम शतिलगम् सहस्रिणम् वैश्वानरवाजमग्ने तमोतिभिः वैश्वानरस्य सुभगौ स्यामराजाहिकम् भुवनानामभिश्रीः यो जातोऽविष्टमिदम् विदष्टे वैश्वानोऽव्यथयसूर्येण अवदेहेणो वर्णनमोभिरवयज्ञेभिर्भिः क्षयन्नस्मभ्यमसुरप्रदेशो राजन्येनागुम् शिलिश्वतः कृतानि उदुत्तमम् वर्णपाशमस्मधवाशमम् यमाध्यमग्न्यश्रथाय अथा वयमादित्यव्रते तवानागसो अतिदये स्याम अधिक्रामिण्णो अकारिणम् जिष्णारश्वस्य वादिनः सुरभिनामुखागरप्रणायोगुंश्रितारिषत् आदधिक्राः सवता पञ्चकृष्टे सूर्यज्योतिषापस्तदान सहस्रताश्रतता वार्यर्वाणक्तमद्वासमिमावचागुंसि अग्र्यमोर्धा भुवः मरुतो यद्धवो दिवः सुम्मायन्तो हवामहे आ
तो नवगंतनाशर्म शनाधा तो निदाशुकेस्पभ्यंतायंतरयत्तृणस्वीर हरिजन्नवर्षर्म गो हरिज पात्र महेमोदातरगुंसुप्रदानामृतस्येम सुभिक्षत्रामजरन्देवरोचेगुंसुधर्मानमदिजेगुं सुप्रणीतिम् सुत्रामानम् पृथिवेर्द्यामनेहसगुं सुशर्मानमदिजेगुं सुप्रणीतिम् दैवेन्नामज्ञस्तरित्रामनागसमस्रवन्देमारुहेमास्तष्टये इमागुं सुनाभमारुहगुं सदारित्रागुं शरस्भ्याम् अच्छद्राम् पारयिष्णम् ओजुषा प्रजाधन बृहस्पति प्रसोद यजमान इहमारिषदे आशिरमधिमधिध्यक्षमसी हरिशि वैश्वानरम वैश्वेलोदोदाहस्वारादे सहस्वारादे यतः सहस्वृतना सहस्वृतं यतः सहस्रवेन्माजिन्वाज्ञस्याज्ञमसिधत्यस्य त्वाभिघारयामिदस्य पञ्चानां द्वावातानायन्द्राय धत्राय गृह्णामि पञ्चानां त्वक्रूरायन्द्राय धत्राय गृह्णामि पञ्चानां त्वादिशायन्द्राय धत्राय गृह्णामि पञ्चानां त्वा पञ्चजनानां यन्द्राय धत्राय गृह्णामि जरा स्वा पञ्चभिरस्य यन्त्राय धत्राय गृह्णामि ब्रह्मण स्वाय यन्त्राय धत्राय गृह्णामि क्षत्रस्य त्वजसे यन्त्राय धत्राय गृह्णामि विजयत्वा यन्त्राय धत्राय गृह्णामि सुवेद्यायत्वा गृह्णामि सुप्रजास्वायत्वा गृह्णामि राजस्पोषायत्वा गृह्णामि ब्रह्मवत्रदायत्वा गृह्णामि भोरस्मागतं हविर्देवानामाशिषो यजमानस्य देवानां त्वा देवताभ्यो गृह्णामि कामाय त्वा गृह्णामि ध्रुवोऽधिध्रुवोऽहं सदादेव भूया सन्धेरश्चेत्तावशुग्रोऽहं सदादेव भूया समुग्रश्चेत्तावशुभोरस्य विभोरहं सदादेव भूया समविभोस्त्यक्त्वावशुभिर्जिनद्वित्वा ब्रह्मणा देव्येन हव्यायास्मै वोढवे यादवेदः इन्धानास्त्वासु प्रजलः सुवीराज्योग्येवेम बलिहृतो भयन्ते यन्मे अग्ने अस्य यज्ञश्रेष्व्याद्यद्वा स्कन्दादाज्ञस्योतविष्णो तेन हन्यसमर्थनम् धर्मरागमैनम् दधामि निरृत्यापस्ते भोर्भुवस्वरुक्षुष्माग्ने यजमाना येषिषुष्माभिदासते अग्ने देवे धमन्विद्धमन्त्रयित्वामर्त्यस्य देहो धर्मोर्धन्नाधिघर्मि राजस्पोषाय सुप्रजास्त्वाय सुवीर्याय मनोधिप्राजावत्यम् मनसा मा भूतेनाविषवागस्यैन्द्रियधवद्रक्षयणे वाचा मेन्द्रियेणाविषवसन्तमदूनाम् प्रीणामि समाः प्रीतः प्रीणातु ग्रेष्णमदूनाम् प्रीणामि समाः प्रीतः प्रीणातु ृषादतूनाम् प्रीणामि कामाः प्रीताः प्रीणन्तु शरदमृदूनाम् प्रीणामि कामाः प्रीताः प्रीणातु हेमन्तशिलामृतूनाम् प्रीणामि कौमाः प्रीतौ प्रीणेतामग्ने सोमयो रहन्देव यज्ञया चक्षुष्मान् भूयादमग्ने रहन्देव यज्ञया नादो भूयादन्दब्धिरस्कलब्धो भूयादमुन्दभेदमग्ने सोमयो रहन्दे देव यज्ञया वृत्रः भूयासमिन्द्रामिजोरहन्देव यज्ञयेन्द्रियाव्यन्नादो भूयासमिन्द्रस्याहन्देव यज्ञयेन्द्रिया वे भूयासं महेन्द्रस्याहन्देव यज्ञया देवानं महिमानं गमेयमग्नेष्टकृतोऽहन्देव यज्ञया युष्मा यज्ञेन प्रतिष्ठाङ्गमेयम्
अग्निम् मातुविष्टात्मादुसमिताघतकम् साद्यो मेन्ति दूरे राधीयति समेतेन जेषकम् स्वरूपवर्षवन्नये भीमान् भद्रान् दुर्यागम् अभ्येहि मामनोव्रतान्यशीर्षाणि गर्भमिडये यदि तये हितरस्पत्ये हिरन्ति रसिमतिरसिजुष्टिन्ते श्रीयोपहूतौ पहवन्ते श्रीयथा मे सत्याधीरस्येज्ञस्य भूयादरे ज्ञोऽधिवगम् रोहतु यज्ञोऽधिवम् गच्छतु यो देवयानः पन्थास्तेन यज्ञो देवागुमप्ये तस्मास्मिन्द्र इन्द्रियम् दधा तस्मान् राजभूत यज्ञाश्च चन्दामस्मासु सन्तादिरस्तानः प्रियादुष्टिरतिजुषस्वजुष्टानो जुष्टिम् देगमे यम्मज्योतिर्जुषतामाज्यमिच्छिन्नम् यज्ञ धातो बृहस्पतिस्तनुदामिमन्ना विश्वे देवादिहमादयन्ता ब्रह्मबिन्वस्वदो मे माक्षादि कुर्वतो मे मोपदसत्प्रजापयर्भावोऽस्योर्जस्वान् वयस्वान् प्राणापानो मे बाह्यमानव्यानो मे बाह्यदानव्यानो मे बाह्यक्षितोऽस्य क्षित्ये त्वा मामे क्षेष्ठामुत्रामुष्मिल्लोके बर्हिषोऽहम् देव यज्ञया प्रजावान् भूयासन्नरासगुंसस्याहम् देव यज्ञया पशुवान् भूयासमग्नेऽस्व्यप्रकृतोऽहम् देव यज्ञया युष्मान् यज्ञेन प्रतिष्ठाङ्गमेयमग्नेरहमुद्युजिमनोद्येन सोमस्याहमुद्युजिमनोद्येनमग्नेरहमुद्युजिमनोद्येनमग्ने सोमयोरहमुद्युजिमनोद्येनमिन्द्राग्नियोरहमुद्युजिमनोद्येनमिन्द्रस्याहमुद्युजिमनोद्येनमिन्द्रस्याहमुद्युजिमनोद्येनम् महेन्द्रस्याहमुद्युजिमनोद्येनमग्नेऽस्तिष्ठकृतोऽहमुद्युजिमनोद्येनम् वाजश्च वा प्रथवेनो ग्राभेणोदग्रभीर अथा समत्रागम् इन्द्रो मे निग्राभेणाधरागम् अगः उद्ग्राभम् च निग्राभम् च ब्रह्म देवावेवृधन् अथा समत्रानिन्द्राग्निमे विशोचेनान्यस्यताम् ेवाग्मनाशिशोकोहकामानिन्द्रवन्दोपनामहे धुक्षेमहे प्रजाविषम् त्वाग्निर्देवताङ्गमयधभ्याम् द्वेन्द्रो देवताङ्गमयत्तेजसेन त्वा सूर्यो देवताङ्गमयधृपितमुञ्चामिरसनापिरस्मेरयोगायानि परिचर्तनाभ्यर्ता तस्माद्रविणम् यच्च भद्रम् प्रणोः ब्रूताम् भागधाम् देवतासु विष्णाश्रयोरहम् देव यज्ञया यज्ञेन प्रतिष्ठाङ्गमे यगम् सोमस्याहम् देव यज्ञया सुरेतारेतो द्विजीयत्वष्टुरहम् देव यज्ञया वसूनागम् रूपम् उषेयम् देवानाम् पत्नीरग्निर्गृहवतिर्यज्ञस्य विधुनन्तयोरहम् देव यज्ञया मिथुनेन प्रभूयासम् वेदो द्वित्तिरसि विजेय कर्मासि करुणमसि क्रियासकम् शरीरसि सविदासि समेयम् कृतवन्तम् रायणकम् रायस्फोटकम् सहस्रिणम् वेदो ददातु वाजिनम् आप्यायताम् ध्रुवाघृतेन यज्ञम् यज्ञम् प्रतिदेवयद्भ्यः सूर्यागामूधोदित्या उपस्थपुर्धारा पृथिवी यज्ञे अस्मिन् प्रजापते विभान्नाम लोकस्तस्मिग्रस्त्वा दधामि ग्रहयजमानेन सदसिदम् मे भूयाः सर्वमसि सर्वम् मे भूयाः पूर्णमसि पूर्णम् मे भूया अक्षितमसि मामे श्रेष्ठाः प्राच्याम् दिशि देवादित्विजो मार्जयन्ताम् दक्षिणायाम् दिशि मासात् पितरो मार्जयन्ताम् प्रतीच्याम् दिशिग्रहाः पशवो मार्जयन्तामुदी ोषधयो वनस्पदयो मार्जयन्ता भोर्ध्वायाम् दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् विष्टाक्रमा
्रेण छन्दसाक्रमेण छन्दसान्तरिक्षमन विक्रमेण विष्णोक्रमास्य यतो हन्ता जागतेन छन्दसाधिक्रमेण अगन्मसुभस्वरगन्मसन्दृशस्तेमाचित्स्रियत्ते तपस्तस्मै तेमावृक्षितुभोरभिस्तेष्ठोरश्मे नामा युद्धा अस्यायुर्मेधेहिवज्जोधा अधिवज्जो मयि देहि तमहमहं भ्रातृव्यमाभ्यो दिग्भ्योऽस्ते दिवोऽस्मादन्तरिक्षादस्ते पृथिव्या अस्मादन्नाध्यान्निर्भजामि निर्भक्तस्वयम् भीष्मः सञ्जातिषा भूमैन्द्रेमावृतमन्वावर्ते समहम् प्रजया संमया प्रजा समहगम् रायस्पोषेण संमया रायस्पोषस्वमिद्धो अग्ने मेदीदिहि समेद्धाते अग्ने देद्या संवसुमायज्ञावसीयान् भूया समग्न आयोगम् शिववसासुवाद्यमिषञ्चनः आरे पाधस्पदुच्छुना अग्नेपवस्वस्तपास्त्रैवर्चस्वेयम् तथपोषकम् रयम् मये अग्ने गृहपते सुगृहपतिरहन्त्वया गृहपतिना भूया सुखम् सुगृहपतिर्मया त्वम् गृहपतिना भूया शतकम् हिमास्तामासि शमासासे तन्त्रवे ज्योतिष्पदेन्तामासि शमासासे पुष्पये ज्योतिष्पदेन्द्रस्त्वायिणग्निधत्ताविमुञ्जत्वग्नेः प्रथमने प्रथमचारिषन्तरशघन्तन्वे राधियज्ञापभूवसाभूवस प्रयज्ञे तवावृधे ेवानामधिपतिर्बभूवत अस्माकम् अधिपतिम् करोत् वयज्ञस्यामवदयोरहीना गोमागुम् अग्नेऽभिमागुम् अश्वीयज्ञानिर्वत्सकाशसमिलप्रमृष्यः इदावागम् येषो असुरप्रजावान् देर्ध्वरयः पृथबुद्धस्तभावान् यथा वे समत सोमा एवम् वा एते समत यज्ञायुर्दर्शपोर्णमासोकस्य वाह देवा यज्ञमागच्छन्ति कस्य प्राणबहूना यजमानानां यो वे देवता पूर्वः परिगृह्णाशिषयेनाश्वो भूते यजत एतद्वै देवानामायतनं यदाहमयीयोन्दराग्ने पशूनां गार्भवत्यो मनुष्याणां वाहार्यवचनकृतनामग्ने गृह्णाति स्म एवायतने देवता परिगृह्णादिताश्वो भूते यजत भयेन वेमेभ्योऽग्रव्रतपतिर्ब्राह्मणो व्रतभद्वतमुपेष्यन् ब्रूयादग्ने व्रतपदे प्रसञ्चरिष्यामे यज्ञर्वे देवानाम् व्रतपतिस्तस्मानेव प्रतिप्रोच्य व्रतमालभते परिगृषा पूर्णमादे व्रतमुपैति वत्सैरमा भास्यायामेतध्ये यो रागतनुपस्ते यः पूर्वश्चाग्रपरस्तेत्याहुर्मनुष्या इन्वा उपस्ते न विक्षन्ति किमु देवायेषान्न वा वसा न वास्मिंशो यक्षमाणे देवता वसन्ति एवम् विद्वानग्निमुपस्त्रिणादियजमानेन ग्राम्याश्च वसवो वरुभ्या आरण्याश्चेत्याहुर्यद्ग्राम्यानुपवसति तेन ग्राम्यानवरुन्धे यदारण्यस्य ्यादारण्यस्याश्नादेन्द्रियम् वारण्यमिन्द्रियमेवात्मन्धत्ते गतनाश्वानुभवत् क्षोधकस्यात्मीनाद्रुद्रश्रवशोनभिमन्ये तापोऽश्नादितन्नेवाशितन्नेवानधिन्नक्षोधको भवदिनाश्चरुद्रपशोनभिमन्यदेवद्रोवैयज्ञः क्षुत्खलु वै मनुष्यश्रद्धातुर्योगतनाश्वानुभवस देवद्रेणैव साक्षाक्षुधम् धातुर्यगम् हन्ति ॐ यो वै
श्रद्धा मनारभ्य यज्ञेन यजते नास्येष्टाय श्रद्धतते प्रणयति श्रद्धा वा आपश्रद्धामेवारभ्य यज्ञेन यजत उभयेऽस्य देव मनुष्यायिष्टाय श्रद्धतते तदाहुरति वा एतावर्तन्ने दन्त्यति वाचं मनो वा वैतानाति नेदन्त्येति मनसा प्रणयति यं वै मनो न गैवैनाः प्रणयत्र स्कन्नहवेर्भवति एवं वेदयज्ञायुधानि सम्भरति यज्ञो वैयज्ञायुधानि यज्ञमेव तत्सम्भरति यदेकमेककं सम्भरे पितृदेवत्यानिश्चर्यत्सह सर्वाणि मानुषानि द्वे द्वे सम्भरति यार्जान वाक्ययोरेव रूपं करोत्यथो मिथुनमेव यो वै दश यज्ञायुधानि वेदमुखतो यज्ञः कल्पते स्भ्यश्च कपालानि चाग्निहोत्र हवने च शूर्पञ्चकृष्णादिनञ्ज संयाचो लोकलञ्ज मुखलञ्ज त्रिषच्चोपलादेतानि वै दश यज्ञायुधानि एवं वेदमुखतो यज्ञः कल्पते यो वै देवेभ्यः प्रतिप्रोच्य यज्ञेन यजते जुषन्ते स्य देवा हव्यगं हवैर्निरूप्यमानमभिमन्त्रयेताग्निम् होतारमिहतगं हुवैति देवेभ्य एव प्रतिप्रोच्य यज्ञेन यजते जुषन्ते स्य देवा हव्यमेष वै यज्ञस्य गृहो गृहे त्वैव यज्ञेन यजते तदु लित्वा वाचं यच्छति यज्ञस्य धृत्या अथो मनसा वै प्रजापतिर्यज्ञमतनुतमनसैव तद्यज्ञं तनुते रक्षसा मनन्नवचारायो वै यज्ञं योग आगते युनक्ति युङ्केयं जानेकस्त्वायुनक्ति सत्त्वायुनक्त्वित्याह प्रजापतिर्वैकः प्रजापतिनैवैनं युनक्ति युङ्केयं जानेषु प्रजापतिर्यज्ञानसृजताग्निहोत्रं चाग्निष्टोमञ्चपौर्णमासीञ्चोक्ष्यं जामावास्यान्दादिहात्रं च तानुदमिमेतगावदग्निहोत्रमासीत्तावानग्निष्टोमो यावदे पौर्णमासीतावानुख्यो यावत्यमावास्या तावानतिरात्रो एवं विद्वानग्निहोत्रं जुहोति यावदग्निष्टोमेणोपा प्नोति तावदुपाप्नोति एवं विद्वान् पौर्णमासीयजते यावदुच्छेणोपाप्नोति तावदुपाप्नोति एवं विद्वानमावास्याञ्जते यावदति रात्रेणोपाप्नोति तावदुपाप्नोति परमेष्ठिनो वाग्यज्ञोग्रहासीत्तेन स परमान् काष्ठामगच्छत्तेन प्रजापतिर्निरवास त्तेन प्रजापतिः परमा काष्ठामगच्छत्तेनेन्द्रम् निरवासागयत्तेनेन्द्रः परमा काष्ठामगच्छत्तेनाग्ने सोमौ निरवासागयत्तेनाग्ने सोमौ परमान् काष्ठामगच्छदान्येवं विद्वान् दर्शपूर्णवासो यजते परमामेव काष्ठाम् गच्छति यो वै प्रजातेन यज्ञेन यजते प्रजया पशुभिर्मिथुनैर्जायते द्वादशमासाः संवत्सरो द्वादश द्वन्द्वानि दर्शपूर्णमासयोस्तानि सम्पाद्यानेत्याहुर्वत्सञ्जोपापसृजत्युखान् चाधिश्रयत्यवदहन्ति दृढदौ च समाहन्त्यधिजपपदेन पालानि चोपदधादि पुरोटासञ्चाधिश्रयत्याद्यं च स्तम्भयुश्च हरत्यभिजगृह्णादि वेदिं च परिगृह्णादि पत्नी सन्नक्यति प्रोक्षणेश्चा साधयत्याज्यं चैतानि वै द्वादश द्वन्द्वानि दर्शपूर्णमादयोस्तानि एवं सम्पाद्य यजते प्रजातेनैव यज्ञेन यजते प्रजया पशुभिर्मिथुनैर्जायते ध्रुवोऽसि ध्रुवोऽहकं स जाते च भूया समित्याह ध्रुवानेवैनाम् कुरुत उग्रो शुग्रोऽहकं स जाते च भूया समित्याः प्रतिवादिन एवैनाम् कुरुते विभोरश्च विभोरहकं स जाते च भूया समित्याह एवैनम् प्रत्युत्पिपीते तमुपास्यते युनज्मित्वा ब्रह्मनादैर्येनेत्याहैषवाग्नेर्योगस्तेन नैवैन
यज्ञस्य वैषमर्थेन देवा सुवर्गम् लोकमायन यज्ञस्य व्यर्थेनासुरान् पराभावयन यन्मे अग्ने अस्य यज्ञस्य दृश्यादित्याह यज्ञस्यैव तत्समृद्धेन यजमानः सुवर्गम् लोकमेत यज्ञस्य व्यर्थेन भ्रातुर्व्यान् पराभावयत्यग्निहोत्रमेताभिर्व्याहृतेभिरुपसादये यज्ञमुखम् वा अग्निहोत्रम् ब्रह्मेता व्याहृतयो यज्ञमुख एव ब्रह्म गुरुते संवत्सरे व्याकृतयेताभिरेवोपसादये ब्रह्मणैवो भयतः संवत्सरम् परिगृह्णाति दर्शपोर्णमासो चातुर्मास्याभमानयेताभिर्व्याहृतेभिर्हवे दुष्यासादरे यज्ञमुखम् वै दर्शपोर्णमासो चातुर्मास्यानि ब्रह्मैता व्याहृतयो यज्ञमुख एव ब्रह्म गुरुते संवत्सरे परिजागतयेताभिरेवासादये ब्रह्मणैवो भयतः संवत्सरम् परिगृह्णाति यद्वै यज्ञस्य साम्ना क्रियते राष्ट्रम् यज्ञस्याधेर्गच्छति कृजाविषयम् यज्ञस्याधेर्गच्छत्यथ ब्राह्मणो नाशीर्घेण यज्ञेन यजते सामिधेनेरनुभक्षन् नेता व्याहृतेः पुरस्ताद्दध्याद्ब्रह्मैव प्रतिपदम् कुरुते तथा ब्राह्मणः स्वाशीर्घेण यज्ञेन यजते यम् कामयजमानम् भ्रातृव्यमस्य यज्ञस्याधेर्गच्छेदि तस्यैता व्याहृतेः पुरोनुभाक्यायाम् दध्याद्भ्रातुर्व्यदेवत्या वे पुरोनुभाक्या भ्रातुर्व्यमेवास्य यज्ञस्याशेर्गच्छति यान् कामयेदयजमानान् समावत्येनान् यज्ञस्याशेर्गच्छेदि येषामेता व्याहृतेः पुरोनुभाक्यायार्धर्तयेकान् दध्याद्याज्याये पुरस्तादेकान्याज्यायार्धर्तयेकान्धेनान् समावति यज्ञस्याशेर्गच्छति यथा वै पर्जन्यः सुपृष्टम् वर्षत्ये वै यज्ञो यजमानाय वर्षति स्थलयोधकम् परिगृह्णाशिषा यज्ञम् यजमानः परिगृह्णाति मनोऽधिप्राजापत्यम् मनसा मा भूतेनाभिषेद्याहमनो वै प्राजापत्यम् प्राजापत्यो यज्ञो मन एव यज्ञमात्मन् धत्ते वागस्यैन्द्रियणपद्रक्षयणे वाचा मे इन्द्रियेणाभिषेद्याहैन्द्रिय वै वाग्वाच मे वैन्द्रियमात्मन् धत्ते यो वै सप्तदशम् प्रजापतिम् यज्ञमन्वाय त्वम् वेद प्रतियज्ञेन तिष्ठति न यज्ञाभ्रगंशत आश्रावयेति चतुरक्षरमस्तश्रौषयति चतुरक्षरम् यजेति द्व्यक्षरम् ये यजामः इति पञ्चाक्षरम् द्यक्षरोपकर्तार एष वै सप्तदश प्रजापतिर्यज्ञमन्वाय त्वय एवम् वेद प्रतियज्ञेन तिष्ठति न यज्ञाभ्रगंशते यो वै यज्ञस्य प्रागणम् प्रति ष्ठामुदयनम् वेद प्रतिष्ठितेनारिष्टेन यज्ञेन सग्स्थाम् गच्छत्याश्रावयास्तश्रौषड्यजये यजामहे वषट्कारभेदद्वै यज्ञस्य प्रायणमेधा प्रतिष्ठैतदुदयमञ्जयेवम् वेद प्रतिष्ठितेनारिष्टेन यज्ञेन सग्स्थाम् गच्छति यो वै सोनृतारेदोऽहम् वेद दुहये वैनाम् यज्ञो वै सोनृताश्रावयत्यैवैनामक्पद ुपाभासराज्ञेदमहयित्युपासदद्वषत्कारेण दोग्ध्येष वै सोनृतारेदोहोय एवम् वेद दुहये वैनाम् देवा वै सत्रमासदेशान्दयेतामार्द्राम् पङ्क्तिमपश्यन्नाश्रावयेति पुरोभातमजनयन्नस्तश्रौषणित्यभ्रगम् नम प्रावयन यजेति विद्युतमजनयन ये यजामः यदि प्रावर्षयन्नभ्यस्तनयन् वषत्कारेण ततो वेतेभ्यो दिश प्राप्यायन्ते एवम् वेद प्रास्मे दिश प्यायन्ते प्रजापतिम् त्वो वेद प्रजापतिस्त्वम् वेदयम् प्रजापतिर्वेद सपन्या भवत्येष वै छन्दस्य प्रजापतिनाश्रावयास्तश्रौषड्विजयामहे वषत्कालो य एवम् वेद पुण्या भवति वसन्तमृतूणाम् प्रीणामीत्याह
हर्तवो वै प्रजाजा ऋतो नैव प्रीणादिते स्मै प्रेता यथा पूर्वं कल्पन्ते कल्पन्ते स्मार्दभोगे एवं वेदाग्ने सोमयो रहन्देव यज्ञया चक्षुष्मान् भूया समित्याहाग्ने सोमाभ्यां वै यज्ञश्चक्षुष्मान्ताभ्यामेव चक्षुरात्मन् धत्तेऽग्नेरहन्देव यज्ञयान्नादो भूया समित्याहाग्निर्वै देवानामन्नादस्ते नैवान्नाभ्यमात्मन् धत्ते तद्भिरस्य लब्धो भूया सममुन्दभेजमित्याहैतया वै लभ्या देवासुरानदभ्रुवन्तगैव भ्रातर्यन्दभ्राग्ने सोमयोरहन् देव यज्ञया वृत्रः भूया समित्याहाग्ने सोमाभ्यां वा इन्द्रो वृत्रमहन्ताभ्यामेव भ्रातर्व्यग्रस्पृणुदैन्द्राग्नयोरहन् देव यज्ञयेन्द्रियाव्यन्नादो भूया समित्याहेन्द्रियाव्येवान्नादो भवतीन्द्रस्याहन् देव यज्ञयेन्द्रियावे भूया समित्याहेन्द्रियाव्येव भवति महेन्द्रस्याहम् देव यज्ञया देवानम् महिमानम् गमेयमित्याह देवानमेव महिमानम् गच्छत्यग्ने स्पृष्टकृतोऽहम् देव यज्ञया युष्मारेण प्रतिष्ठाङ्गमेयमित्याहाय देवात्मन् धत्ते प्रतियज्ञेन तिष्ठति इन्द्रम् वो विश्वदस्परिहवामहेजनेभ्यः अस्माकमस्तु केवलः इन्द्रम् नरो नेमधिताः वन्दे यत्पार्यायुरजते धियस्ताः शूरो निषादासवदश्च गान आगोमदिव्रजे भजात्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रतानि तावृणे अनुतेदाय महेन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनसहो यजत्रेन्द्रदेवेभिर्णदेणिषह्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्हयेर्घश्रुत्तम इन्द्रस्य घर्मो अतिथिः आवासु पक्वमैरयासूर्यनूरोहयो दिवि घर्मन्न सामन्तपतासु भक्तभिर्जुष्टङ्गिर्वणसे गिरः इन्द्रमिद्गाचिना बृहदिन्द्रमर्केभिरर्किनः इन्द्रम् वानेरणोषत गायन्दित्वा गायत्रिणोर्चन्त्यर्कमर्किनः ब्रह्माणस्त्वाशतक्रतवुद्धगुम् शमिव ये विरे अगुम्भोमुजे प्रभरे मामनेषामोषिष्ठता पुण्ये सुमतिङ्गृणानाः इदमिन्द्रप्रतिहव्यङ्गभागसत्याः सन्त यजमानस्य कामाः विवेशयन्माधिषणाधिजानस्तवै पुरापार्यादिन्द्रमह्नः अगुम्हसो यत्र वीपरद्यथा नो नावे भयान्तमुभये हवन्ते प्रसम्राजम् प्रथममद्धराणामगुम्भोमुचम् वृषभम् यज्ञियानाम् अपान्नपादमश्विना हयन्तमस्मिन्नर इन्द्रियम् धत्तमोजः विनयेन्द्रमधो दहिणी चायच्छपृतन्यतः रथस्पदन्तमेन्द्रधियो अस्मागुमभिदासति इन्द्रक्षत्रमभिवाममोजो जायथा वृषभजर्षणीनाम् अपालदो जनमित्रयन्द्रमुरुम् देवेभ्यो अतृणोर्लोकम् मृगोलभीमः कुजलातिरेष्ठाः परावराजगामापरस्याः सृगगम् सगुंसाय पपिमिन्द्रजग्मम् विशत्रोऽनुदस्व विशत्रो निर्मृधोनुद विवृत्रस्य हनोरुज विमन्यमिन्द्रभामितो मित्रस्याभिलाषदः रातारमिन्द्रमविता रमिन्द्रगम् हवे हवे सुखभगुंशूरमिन्द्रम् हुवे शक्रम् पुरोनमिन्द्रज्ञ स्वस्ति न मघवा भात्मिन्द्रः माते अस्यागम् सहसा वन्परिष्टावघाय भूम हरिः परादै प्रायस्वनो वृकेभिर्वरोसैस्तव प्रियासः सूरिषः स्याम अनवस्ते रथमश्वायदक्षन्पष्टा वज्रम् पुरोहोदद्युमन्तम् ब्रह्माण इन्द्रम् महयन्तो अर्कैरवर्धयन्नः गेहन्त वावो कृष्णे यत्ते वृणो अर्कमर्चानिन्द्रग्रावाणो अजितिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रे हिताभ्यवर्तन्तरस्योन् ॐ पाक
यज्ञम् वा अन्वाहिताग्नेः पशव उपतिष्ठन् दगिटा खलु वैपाकयज्ञस्यैषान्तरा प्रयाजानो याजानि यजमानस्य लोके बहिदाता वा क्रियमाणामभिमन्त्रयेत रूपवर्णवर्णये हि पशवो वायिना पशो नैवोपह्वयते यज्ञम् वै देवादुत्रणयज्ञोऽसुरागम् मधुहत्ते सुरायज्ञदुग्धाः परा भवनियो वै यज्ञस्य दोहम् विद्वान् यजतेऽप्यन्यम् यजमानम् दुहे सा मे सत्याशीरस्य यज्ञस्य भूयादित्या हैषवै यज्ञस्य दोहस्ते नैवैनम् दुहे प्रत्तावै गौर्दुहे प्रत्येधा यजमानाय दुहये देवा इडाये स्तनायिगोपभूते दिवायुर्भत्सो यरिहोतेनामुपक्वये तर्हि यजमानो होतारवीक्षमानो वायुम् मनसाध्यायेन्मात्रे वत्समुपावसृजति सर्वेण वै यज्ञेन देवाः सुवर्गम् लोकमायन् वागयज्ञेन मनुरश्राम् यक्षेडामनमुपावर्कलताम् देवासुराव्यह्वयन्त प्रतीजेन् देवाः पराजीवसुराः सा देवानुपावर्तत पशवो वै तद्देवानवृणत पशवोऽसुरान च हुर्यम् कामयेता पशुस्यादिति पराजेन्द्रस्येडामुह्वयेता पशुरेव भवति यम् कामयेत पशुमान् स्यादिति प्रतीजेन्द्रस्येडामुपक्वयेत पशुमानेव भवति ब्रह्मवादिनो वदन्ति सत्त्वायिडामुपक्वये श्रीरामभूयात्मानमिडायामुपक्वयेते दिशानः प्रिया सुप्रदोर्त्यर्मघोनेत्याहेडामेवोपहूयात्मानमिडायामुपक्वयदेव्यस्तमिभवायेतज्ञस्यगतिदासामि प्राश्नन्ति सामिमार्जयन्तयेतत्प्रतिमाज्ञव्यक्षय्य ब्रह्मणा देवाः समलधुर्बृहस्पतिस्तरुता विमन्नयित्याह ब्रह्म वै देवानाम् बृहस्पतिर्ब्रह्मणैव यज्ञकम् सन्दधाति विच्छिन्न यज्ञकम् समिमन्दधात्मित्याह सन्तत्यै विश्वे देवा इहमादयन्तामित्याह सन्तत्यैव यज्ञम् देवेभ्यो न दिशति याम् वै यज्ञे दक्षिणाम् ददाति तामस्य पशवो न सङ्क्रामन्ति सकेशयीजानो पशुर्भावको यजमानेन खलु वै तत्कार्यमित्याहुर्यथा देवत्रा शब्दम् कुर्वेतात्मन् पशून् गमयेते दिव्रध्रबिन्भस्वेभ्याह यज्ञो वै ब्रध्नो यज्ञमेव तन्मह यत्यथो देवत्रैव दत्तम् कुरुत आत्मन् पशून् भ्रमयते ददतो मे माक्षायेत्याहाक्षितिमेवोपैति कुर्वतो मे मोपदसदित्याह भूमानमेवोपैति सर्गश्रवाः सौवर्तनसस्तुमिञ्जमोपोजिमुवाजयच्छत्रिणागम् होता भोः कामिडामुपाक्वथा इति तामुपाक्वैति होवाचया प्राणेन देवान् दाधारव्यानेन मनुष्यानपानेन पितृणिति छिनप्ति सा छिनप्ति इति छिनत्येति होवाच शरीरम् वा अस्यैतदुपाक्वथा इति होवाच गौर्वा अस्य शरीरङ्गाम् भावतो तत्पर्यवदताय्या यज्ञे दीयते सा प्राणेन देवान्दाधारयया मनुष्या जीवन्ति सा व्यानेन मनुष्यानेगाम् पितृभ्याघ्नन्ति सा पानेन पितृण एवम् वेदपशुमान् भवत्यथ वैदामुपाक्वैति होवाच प्रजा प्रभवन्ते प्रत्याभवतेत्यन्नम् वा अस्येतदुपाकृथा इति हो वाचौषधयो वा अस्या अन्नमोषधयो वै प्रजा प्रभवन्ते प्रत्याभवन्ति य एवम् वेदान्नादो भवत्यथ वैदामुपाक्वैति हो वाचया प्रजाः परा भवन्तीरनु गृह्णाति प्रत्याभवन्तेर्गृह्णातीति प्रतिष्ठाम् वा अस्येतदुपा इति होवाचेयम् वा अस्ते प्रतिष्ठेयम् वे प्रजाः परा भवन्तीरनुगृह्णादि प्रत्याभवन्तेर्गृह्णादि एवम् वेद प्रत्ययपतिष्ठकृथ वेदामुपाक इति होवाचयस्ये निक्रमणे घृतम् प्रजाः सञ्जीवन्ते पिबन्तीति छिनत्ति सा न छिनत्ति
ీతి హోవాచ ప్రతిజనయతేషవాయిముపాయి హోవాచ వృష్టిర్వాయిర్వృష్ణే క్రమణే శృతం ప్రజా సంజీవంతే పిబంది ఏం వేద ప్రైవ జాయతేన్నాదో భవతి పరోక్షం వా అన్యే దేవా యుజ్యంతే ప్రత్యక్షమన్యే యజ్యజదేయేవ దేవా పరోక్షమిజ్యంతే తానేవ తద్యజతి యదన్వాహార్యమాహరత్యేదేవై దేవా ప్రత్యక్షం యద్బ్రాహ్మణాస్తానేవ తేన ప్రేణాచ్యథో దక్షిణైవాశైషాథో యజ్ఞస్యైవ ఛిద్రమపి దధాతి యద్వై యజ్ఞస్య క్రూరం యద్విరిష్టం తదన్వాహార్యేనాన్వా హరదిదన్వాహార్యస్యాన్వాహార్యత్వం దేవదూతా వా ఏతే దృప్తిజోగిదన్వాహార్యమాహరది దేవదూతానేవ ప్రీణాది ప్రజాపతిర్దేవేభ్యయజ్ఞాన్యాది సత్సరిది చానో మన్యతసేతమన్వాహార్యమభక్తమవశ్యప్తమాత్మన్న సత్తసవాగేష ప్రజాపత్యోగిదన్వాహార్యో యస్యైవం విదుషోన్వాహార్యా క్రియతే సాక్షి దేవ ప్రజాపతిమర్ధ్నాప్యపరిమితమిత ప్రజాపతి ప్రజాపతిరాప్యై దేవాదే దేవాగేతం ప్రజాపత్యమన్వాహార్యమపశ్యంతమన్వాహరం దదతో దేవా అభవన్ పరాసురాయస్యైవం విదుషోమన్వాహార్యా క్రియతే భవత్యాత్మనా పరాస్య భ్రాతుర్యో భవతి యజ్ఞేన వా నిష్టీభక్తేన ీయస్వం విదుషోన్వాహార్యా క్రియతే సత్వేష్టా పూర్తి ప్రజాపతేర్భాగోసేత్యాహ ప్రజాపతిమేవ భాగేయేన సమర్థయత్యోర్జస్వాన్ పయస్వానిత్యాహోర్జమేవాస్మిన్ పయోదధాది ప్రాణాపాణౌ మే పాహి సమానవ్యానౌ మే పాహేత్యాహాశిషమేతామాశాస్తేక్షితాస్తేక్షిత్యే ష్మల్లోకయ్యాహక్షీయతేవాష్మల్లోకేన్న మిత ప్రధానగ్యముష్మల్లోకే ప్రజాపజీవందిగదేవమభివృషత్యక్షితిమేవైమద్గమయదిమల్లోకేన్న క్షీయతే బర్హిషోహం దేవయజ్జయా ప్రజావాన్ భూయా సమిత్యాహ బర్హిషా వై ప్రజాపతి ప్రజాసృజతేనైవ ప్రజాసృజతేన రాశగుంసస్యాహం దేవయజ్జగా పశువాన్ భూయా సమిత్యాహ నరాశగుంసేన వై ప్రజాపతి పశూన సృజతేనైవ పశూన్ సృజతేగ్నే స్పృష్టకృతోహం దేవయజ్జయా యుష్మాన్ యజ్ఞేన ప్రతిష్టాంగమే విద్యాహాయరేవా ధత్తే ప్రతియజ్ఞేన తిష్టతి దర్శపూర్ణమాసయోర్వై దేవా ఉద్యతి మనోజయం దర్శపూర్ణమాసానపాణుదంతాగ్నేరహముద్యతి మనోజ్యేషమిత్యాహ దర్శపూర్ణమాసయోరేవ దేవతానాయమానముద్యతి మనోజ్జయతి దర్శపూర్ణమాసాభ్యాం భ్రాతృవ్యానపనుదేవాచవదేభ్యాం వ్యూహత్యన్నం వై వాచోన్నమేవాపరుంధే ద్వాభ్యాం ప్రతిష్ఠత్యేయో వై యజ్ఞస్య బౌధో విద్వానేదవభయదేవ యజ్ఞం తు హే పురస్తాచోపరిష్టాచైషవా అన్యో యజ్ఞస్య దోహగిడాయామన్యో యరిహి హోతా యజమానస్య నామ గృహ్ణీయా తరిహి బ్రూయాదేమా అగ్మన్నాశిషో దోహకామా ఇది సగ్గస్తుతా ఏవ దేవతా దుహేథో ఉభయదేవ యజ్ఞం తు హే పురస్తాచోపరిష్టాచ రోహితేన త్వాగ్నిర్దేవతాంగమయద్విత్యాహైతే వై దేవాశ్వాయమాన ప్రస్తరోగదేతే ప్రస్తరం ప్రహరది దేవాశ్వైరేవ యజమానకం సువర్గం లోకం గమయదివితే ముంజామిరసనామిరశ్మీనిత్యాహైషవాగ్నేర్విమోకస్తేనైవేన విముంచతి విష్ణా శయ్యోరహం దేవ యజ్ఞయా యజ్ఞేన ప్రతిష్టాంగమే యమిత్యాహ యజ్ఞో వై విష్ణుర్యజ్ఞ
एवान्तरः प्रतिष्ठति सोमस्याहन्ते यज्ञका सुरे तारेतोऽधिषीयेत्याह सोमो वीरेतोऽधास्ते नैव रेत आत्मन्धत्ते त्वष्टुरहम् देव यज्ञका पशूनागम् रूपम् पुषेकमित्याह त्वष्टा वै पशूनाम् मिथुनानागम् रूपकृत्ते नैव पशूनागम् रूपमात्मम् धत्ते देवानाम् पत्रे रग्निर्गृहपतिर्यज्ञस्य मिथुनम् प्रयोरहम् देव यज्ञया मिथुनेन प्रभूया समित्या हैतस्माद्वै मिथुना प्रजापतिर्मिथुनेन प्राजायत तस्मादेव यजमानो मिथुनेन प्रजायते वेदोऽधिमित्यरसि विधेयेत्याह वेदेन वै देवासुराणाम् वित्तम् वेद्यमविन्दम् ददद्वेदस्य वेदत्वम् यद्यद्भ्रातुर्व्यस्याभिध्याये तस्य नाम गृह्णीघात्तदेवास्य सर्वम् वृङ्क्ते भृतवन्तम् कुलागिनकम् राजस्पोषकम् सहस्रिणम् वेदो ददातुभाजिनमित्याह प्रसहस्रम् पशूनाप्नोत्यास्य प्रजायाम् भाजी जायते एवम् वेद ध्रुवाम् वैरुच्यमानाम् यज्ञो निरुच्यते यज्ञम् यजमानो यजमानम् प्रजा ध्रुवामाप्यायमानाम् यज्ञोऽन्वाप्यायते यज्ञम् यजमानो यजमानम् प्रजा आप्यायताम् ध्रुवा धृतेनेत्याह ध्रुवामेवाप्यायति कामाप्यायमानाम् यज्ञोऽन्वाप्यायते यज्ञम् यजमानो यजमानम् प्रजा प्रजापतेर्विभान्नाम लोकस्थ तस्मैज्ञस्त्वा दधामि सह यजमानेनेत्याहायम् वै प्रजापतेर्विभान्नाम लोकस्तस्मिन्नेवैनम् दधाति सह यजमानेन ऋक्षत इव वागेतद्यजते यद्यजमानभागम् प्राश्नात्यात्मानमेव प्रीणात्तेतावान् वै यज्ञो यावाने यजमानभागो यज्ञो यजमानो यद्यजमानभागम् प्राश्नाति यज्ञ एव यज्ञम् प्रतिष्ठापयत् एतद्वै सोऽयवसकम् सोदकम् यद्बलिश्चापश्चैतद्यजमानस्यायतनम् यद्वेदर्यत्पोर्णपात्रमन्तर्वेदि निनयति स्वयेवायतने सूयवसकम् सोदकम् गुरुदे सरसि सन्मे भूयायित्याहापो वै यज्ञ आपोपृतम् यज्ञमेवामृतमात्मम् धत्ते सर्वाणि वै भूतानि व्रतमुपयन्तमनोपयन्ति प्राच्यान् दिशि देवाच्युजो मार्जयन्तामि ैष वैतरिसुपूर्णमासयोरवभृथो यान्येवैनम् भूतानि व्रतमुपयन्तमनोपयन्ति तैरेव सहावभृथम वैदि विष्णुमुखा वै देवाश्छन्दोऽभिरिमान् लोकानपजेयमभ्यजयन यद्विष्णुक्रमान् क्रमते विष्णुरेव भूत्वा यजमानश्छन्दोऽभिरिमान् लोकानपजेयमभिजयति विष्णाक्रमास्यभिमाधिहेत्याह गायत्री वै पृथिवेत्रेष्ट भमन्तरिक्षम् जागते द्योरानुष्टभेर्दिशन्दाभिरेवेमान् लोकानि यथा पूर्वमभिजयति अगन्वसुभः सुवरगन्मेत्याह सुवर्गमेव लोकमेति सन्दृशस्ते माचित्सिगत्ते तपस्तस्मै देवाभिक्षेत्याह यथा यजुलेवैतत्सुभोरशिष्येष्ठो रश्मी नामायुद्धास्यायुर्मेधेहीत्याहाशिषमेवैतामाशास्ते प्रभागेशोऽस्मान् लोकाच्यवदेयो विष्णुक्रमान् क्रमते सुवर्गाय हि लोकाय विष्णुक्रमाः क्रम्यन्ते ब्रह्मवादिना वदन्ति सत्त्वे विष्णुक्रमान् क्रमे देवान् लोकान् भ्रातृव्यस्य संविद्य पुनरिमम् लोकम् प्रत्यवरो हेदित्येष वा अस्य लोकस्य प्रत्यवरोहो यदा हेदमहममम् भ्रातृव्यमाभ्यो विभ्योऽस्यैति वैतीमानेव लोकान् भ्रातृव्यस्य संविद्य पुनरिमम् लोकम् प्रत्यवरोहति सञ्ज्योतिषा भूममित्याहास्मिन्नेव लोके प्रतिष्ठत् ैन्द्रेमावृतमन्वावर्तयित्याहासौ वा आदित्य इन्द्रस्तस्यैवावृतमनुपर्या वर्तते दक्षिणा पर्या वर्तते स्वमेव
दक्षिणार्धात्मनावीर्यावत्तरोऽसो आदित्यस्यैवावृतमन पर्यावर्तते समहम् व्रजया सम्मया प्रजेत्याहाशिषमेवैतामाशास्ते समिद्धो अग्ने मे दीदिः समे धाते अग्ने दीद्या समित्याह यथा यजुरेवैतद्वसुमान् यज्ञोपसीयान् भूया समित्याहाशिषमेवैतामाशास्ते बहुवैकारिकवत्यस्यान्ते मिश्रमिव चर्यदाग्निपावमानेभ्याङ्कारिकवत्यमुपतिष्ठते पुनात्रेवाग्निम् पुनीत आत्मानम् त्वाभ्याम् प्रतिष्ठित्या अग्ने गृहपद इत्याह यथा यजुरेवैतच्छतकम् हिमालित्याह शतन्ता हेमन्तानन्धिये दिवा वैतदाकपुत्रस्य नाम गृह्णात्यन्नादमेवैनम् करो जिलामाधिसमासासेतन्तमे ज्योतिष्पदेवीयप्रोजाद्यस्य पुत्रो जातस्यात्तेजस्वेवास्य ब्रह्मवर्चसि पुत्रो जायतेतामाधिसमासादेवस्मै ज्योतिष्पदेवीयप्रोजाद्यस्य पुत्रो जातस्यात्तेजगेवास्मिन् ब्रह्मवर्चसम् दधाति यो वै यज्ञम् प्रयुज्यन विमुञ्जत्य प्रतिष्ठानो वै सहस्वायुनक्युतत्वा विमुञ्जत्वित्याह प्रजापतिर्वेगः प्रजापतिनैवैनयुनक्ति प्रजापतिना विमुञ्चति प्रतिष्ठित्यायेश्वरम् वै व्रतमविशिष्टम् व्रतोऽग्नेः व्रतपदे व्रतमचारिषमित्याह व्रतमेव विसृजते शान्त्या अप्रदाहायपरानुभावयज्ञये दिननिवर्तते पुनर्यो वै यज्ञस्य पुनरारम्भम् विद्वानेतमभिनिवर्तते यज्ञोपभूवसा बभूवेत्याहैष वै यज्ञस्य पुनरारम्भस्तेनैवैनम् पुनरानभतेन वरुद्धा वा एतस्य विराड्याहिताद्यः सन्नदभः पदवः खलु वै ब्राह्मणस्य सभेष्ट्वा प्रामुक्रम्य ब्रूया गोमागम् अग्नेऽभिमागम् अश्वी यज्ञयत्यवदभागम् रुन्धे प्रसहस्रम् पशोनाप्नात्यास्य प्रजायाम् बाजी जायते देवसविद प्रसुभयज्ञम् प्रसुभयज्ञपतिम् भगाय दिव्यो गन्धर्वः केतपो केतन्नः पुनातु वाचस्पतिर्वाच मध्यस्वदादिनः इन्द्रस्य वज्रो शिवात्रभ्यस्तजायम् वृत्रम् मध्यात् वाचस्य न प्रसवे मातरम् महीमदिजन्नाम वचसागरामहे यस्यामिदम् विश्वम् भुवनमाविवेशतस्यान्नो देवः सविता धर्मसाविशद् अप्सन्तरमृतमप्सुभेणजमपामुद प्रशस्तिष्वश्वा भव समाजिनः वायुर्वा त्वा मनुर्वा त्वा गन्धर्वाः सप्तविंशतिः ते अग्रे अश्वमायुञ्जन्ते अस्मिन् जवमादधुः अपान्नपादाशुहे मलिकपूर्म्यः ककुद्मान् प्रदोर्चर्वाचसातमस्ते नायम् वाचकम् सेत् विष्णाक्रमादिविष्णाक्रान्तमधिविष्णार्विक्रान्तमस्यङ्कौर्मिङ्गाभितोरथञ्जौ ध्वान्तम् वातार्कमनुसञ्चरन्तो दूरेः गिरिन्द्रियाभान्वधत्रीयः पप्रयः पारयन्तो देवस्याहकम् सविदुः प्रसवे बृहस्पतिना वाजलिताभाजञ्जेषम् देवस्याहकम् सविदुः प्रसवे बृहस्पतिना वाजलितावरिष्ठन्नाककुम् रुहेयमिन्द्राय वाचम् वदतेन्द्रम् वाचम् जापयतेन्द्रो वाचमजयित् अश्वाजनिवाजि निवाजेषु वाजिने भक्त्यश्वान् समत्सु वाजय अर्वासि सप्तरसि वाज्य शिवाजि नो वाजम् धावत मरुताम् प्रथमे जयत वियोजनामि मेऽध्वमध्वनः प्रभ्रेतकाष्ठाम् गच्छत वाजे वाजेवदवाजिनो नो धरेषु विप्रा अमृतार्जज्ञाः अस्य मध्वप्युवदमादयध्वम् तृप्तायातपतिभिर्देवयानैः तेनो अर्वन्तो हवनश्रुतो हवम् विश्वे शृण्वन्तु वाजिनः विदर्द्रवस्रहस्रथा मेधसा तादनिष्यवः महोरेरत्रयुंसविषेषु जभ्रिजे षण्णा भवन्तु वाजिनो हवेषु देवता तामिदर्द्रवः स्वर्गाः जम्भयन्तो हिमृगकुम् रक्षागुंसिसनेऽस्मद्युगवन्नमीवाः एतस्य वाजे क्षिपणिन्तुरन्यति ग्रीवायाम् बद्धो अपि कक्ष आसने
ऋतुन्दधिग्राम सन्तवे प्रथामङ्गागस्त्यम् वापणी फणत् तस्मास्यद्रवदस्वरम् निडः पर्णम् न वेरनुवादिप्रगर्भिणः श्येनस्य वध्वजतो अङ्गसंवदधिक्रावण्णः सहोर्जादरित्रदः आमावाजस्य प्रसवो जगम्यादाद्या वा पृथिवी विश्वशम्भो आमागन्ताम् वितरा मातरा च मा सोमो अमृतत्वा जगम्यात् वाजिनो वाजजितो वाजगम् सरिष्यन्तो वाजम् जेष्यन्तो बृहस्पतेर्भागमवजिघ्रत वाजिनो वाजजितो वाजगम् सधृभागम् स्वभाजम् जिगिभागम् स्व बृहस्पतेर्भागे निमृध्वमियम् वत्सा सत्या सन्धा भूद्यामिन्द्रेण समधत्समजीजिपदवनस्पतेन्द्रम् वाजम् विमुच्यध्वम् क्षत्रस्योऽल्पमसि क्षत्रस्य योनिरसिजायये हि सुभोरोहा वरोहा वरिसुवरहन्ना उभयोः सुभोरोक्ष्यामि वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुभश्च मूर्धाय व्यष्टियश्चान्त्यागिनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पता श्रोत्रयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पतागुम् सुवर्देवागुम् अगन्मामृता अभोम प्रजापते प्रजा अभोम समहम् प्रजया संमया प्रजा समहगुम् राजस्पोषेण सम्मया राजस्पोषोन्नायत्वान्नाद्यायत्वा वाजायत्वा वाजजित्याये त्वामृतमसि पुष्टिरसि प्रजननमसि वाजस्येवम् प्रथमः सुषुभे अग्रे सोमगुम् राजानमोषधेष्वप्सु तास्मभ्यम् मधुमतेर्भवन्तु वयगुम् राष्ट्रे जाग्रियाम पुरोहिताः वाजस्येदम् प्रथम आपभूमे वाच विश्वा भुवनानि सर्वतः सविराजम् पर्येति प्रजानम् प्रजाम् पुष्टिम् वर्धयमानो अस्मे वाजस्ये माम् प्रथमशिश्रिगे दिवमिमाच विश्वा भुवनानि सम्राट् अयित्सन्दन्दापयत प्रजानम् त्रयञ्चनः सर्ववीरान् नियच्छतु अग्ने अच्छावदेहनः प्रतिनः सुमना भव प्रणोयच्छ भुवस्पदे धनदा असिनस्त्वम् प्रणोयच्छ त्वर्यमा प्रभगः प्रबृहस्पतिः प्रदेवाः प्रोतसोनुता प्रवाग्देवी ददातु नः हरिगमनम् बृहस्पतिमिन्द्रम् दानायचोदया भारम् विष्णुकुम् सरस्वतीकुम् सवितारम् च वाजिनम् सोमकुम् राजानम् वरुणमग्निमन्वारभामहे आदित्यान् विष्णुकम् सौर्यम् ब्रह्माणम् च बृहस्पतिम् देवस्य त्वाधविदः प्रथमेऽश्विनाद्बाहुभ्याम् ओष्णाहस्ताभ्यागम् सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्नेस्त्वासाम् राज्येनाभिषिञ्जामीन्द्रस्य बृहस्पते स्वासाम् राज्येनाभिषिञ्जामि अर्गेकाक्षरेण वाचमुदयेणश्विनोऽव्यक्षरेण प्राणापानामुदयताम् विष्णुस्त्यक्षरेण त्रेन्दोकानुदयत्स्वामश्चतुरक्षरेण चतुष्पदप्रशोमुदयत्पूषा पञ्चाक्षरेण पङ्क्तिमुदय धाता षडक्षरेण षडतोऽनुदयन् मरुतः सप्ताक्षरेण सप्तपदाकुम् षट्परीमुदयन् बृहस्पतिरष्टाक्षरेण गायत्रीमुदयन् मित्रो नवाक्षरेण देवदग्रस्त्वामुदयन्वरुणोदशाक्षरेण विराजमुदयदिन्द्रेकादशाक्षरेण चष्टभमुदयद्विश्वे देवाद्वादशाक्षरेण जगवेमुदयन्वदवस्त्रयोदशाक्षरेण त्रयोदशग्रस्त्वामुदयन् रुद्राक्षतुर्दशाक्षरेण चतुर्दशग्रस्त्वामुदयन्नादित्या पञ्चदशाक्षरेण पञ्चदशग्रस्त्वामुदयन्नलिष्टोडशाक्षरेण षोडशग्रस्त्वामुदयत् प्रजापतिः सप्तदशाक्षरेण सप्तदशग्रस्त्वामुदयत्
उपयामगृहेतोऽसि निर्धरन्ताद्दृढदम् भवनसुरमिन्द्रायदुष्टम् गृह्णान् मेषतेजोरिन्द्राय कोपयामगृहेतोऽस्यक्षुषदम् त्वा कृतसदम् व्यापसुरमिन्द्रायदुष्टम् गृह्णान् मेषतेजोरिन्द्राय कोपयामगृहेतोऽसि पृथिविषदन्तान्तरिक्षसदन्नाकसदमिन्द्रायदुष्टम् गृह्णान् मेषतेजोरिन्द्राय त्वा ये ग्रहाः पञ्चजनेनागेषा मिश्रः परमजाः तेभ्यः कोशः समुद्दितः तेषाम् विषप्रयाणामिषमोर्जगम् समग्रभीमेषतेजोनिरिन्द्राय त्वा अपागम् रसमुद्वयसगम् सौर्यरश्मिकम् समाभृतम् अपागम् रथस्य यो रथस्तम् वा गृह्णाम् यत्तममेषतेजोनिरिन्द्राय त्वा अया विष्ठा जनयम् गर्वराणि सहिभिर्दुर्वराय गातुः सप्रत्युदयेद्धरुणो मध्वो अग्रव्यस्वायाङ्गत्तनुवाम् तनो मैरयद उपयामगृहीतोऽसि प्रजापदये त्वाजुष्टम् गृह्णाम् मेषजयोनिः प्रजापदये त्वा